तर्हि पञ्चदशोऽध्यायपर्यन्तम् एतत् सर्वं ज्ञानविज्ञानविषये यत् भगवान् वदन् आसीत् तत् सर्वं सम्पन्नम् अभवत् पञ्चदशाध्यायपर्यन्तम्। वास्तविकतः अत्र एव गीतायाः सर्वं तत्त्वज्ञानं समाप्तं। पञ्चदशाध्यायपर्यन्तं यथा भगवान् प्रारम्भं कृतवान् अत्र एकः एव विषयः अस्ति कर्मयोगशास्त्रं। कर्मयोगः आचरणीयः। तदर्थं बुद्धिः सम भवेत्, युक्ता भवेत्, सम भवेत्, बुद्धेः स्थिरता भवेत्। तदर्थं बुद्धिः युक्ता करणीया अस्ति भगवता सह। तर्हि भगवतः स्वरूपं, मूलं स्वरूपं किं, यथार्थं स्वरूपं किम् इति अपि महत्त्वपूर्णम् अस्ति, आवश्यकम् अस्ति। तस्य ज्ञानम् आवश्यकम् अस्ति। अतः ज्ञानविज्ञान इति विषयस्य प्रारम्भः जातः। ज्ञानमित्युक्ते पराप्रकृतिः, पराप्रकृति, विज्ञानम् इत्युक्ते अपराप्रकृतिः। अत्र अपराप्रकृतिमध्ये किं किम् अस्ति, यत् सर्वाणि शास्त्राणि, फिजिक्स्, केमिस्ट्रि, बायोलॉजी वा एतत् सर्वं यद् विज्ञानमस्ति तत् सर्वम् अपराप्रकृतिमध्ये अस्ति। तर्हि तत् पराप्रकृति तस्याः परे अस्ति। सा तदेव ब्रह्मतत्त्वं, मूलं ब्रह्मतत्त्वं, पुरुषः इति सर्वं भगवान् वदति। ततः सृष्टेः एतत् सर्वं तु योग्यं, तत्र एकमेव मूलं ब्रह्मतत्त्वं। तदा ततः एव विश्वस्य निर्मितिः भवति। एतत् सर्वं तु अस्ति, किन्तु तत्सर्वं बुद्धिगम्यम् अस्ति एतत् ज्ञानं। तदा तस्य चिन्तनं कथं करणीयं? तर्हि तस्य चिन्तनार्थं श्रद्धा आवश्यकी। तर्हि एतत् सर्वं श्रद्धया करणीयम् इति। तदर्थं श्रद्धा इत्युक्ते भक्तिः। अतः भक्तिविषयः अपि तत्र आगतः। 12 अध्याये अर्जुनस्य प्रश्नः अपि आसीत् कि अत्र किं योग्यम् अधिकं, सगुणभक्तियोग्या वा निर्गुणभक्तियोग्या? भगवान् स्वयं वदति तत्र भेदः एव नास्ति, योग्यमेव, द्वयमपि योग्यं। किन्तु एषः मार्गः, भक्तिमार्गः सुलभः सर्वेषां कृते, निष्कण्टकः। तत्र बहवः कण्टकाः सन्ति तस्मिन् मार्गे, क्लेशाय अस्ति अन्यः मार्गः। अतः भक्तिमार्गः एव श्रेष्ठः। तत्र भक्त्या एतत् करणीयं। किं भक्ति इत्युक्ते केवलं मन्दिरं गत्वा तत्र भजनं कीर्तनम् इति एव नास्ति। भक्ति इत्युक्ते भगवती श्रद्धा, भगवतः स्मरणं प्रतिक्षणम् इति महत्त्वपूर्णं। सा अस्ति भक्तिः। भक्तेः संकल्पना भिन्ना अस्ति। भक्ति इत्युक्ते श्रद्धा, विश्वासः, भगवान् अस्ति तत्र, भगवतः मूलं स्वरूपम् एतत् कीदृशम् अस्ति तस्मिन् विषये श्रद्धा, भक्ति। पुनः तस्य नित्यं स्मरणं, भगवता एतत् सर्वं मम कृते कृतमस्ति, तर्हि तस्य विषये कृतज्ञता। तर्हि अहं भगवता एव अंशः, अहं न भिन्नः। अतः मम शरीरम् इति अपि मन्दिरमेव। मम यत् क्षेत्रमस्ति तद् मन्दिरमेव। मन्दिरे किम् अस्ति? मन्दिरम् इत्युक्ते वास्तु एव अस्ति। वास्तु मध्ये किम् अस्ति? वास्तु मध्ये भगवान् एव, तस्य मूर्तिं स्थापयामः, तत् सगुणरूपम् अस्ति। किन्तु निर्गुणरूपेण प्रत्येकं शरीरे अपि भगवान् एव अस्ति। तर्हि प्रत्येकं शरीरं मन्दिरमिव। तर्हि यथा वयं मन्दिरस्य स्वच्छतां पश्यामः तथैव शरीरमिति अपि मन्दिरं। तस्यापि स्वच्छता, पावित्र्यं बहु महत्त्वपूर्णमस्ति। तर्हि प्रत्येकं शरीरस्य पावित्र्यं रक्षणार्थम् अस्माकमेव दायित्वमस्ति। स्वस्य मन्दिरस्य स्वच्छता, पावित्र्यं रक्षणार्थं स्वस्य एव दायित्वमस्ति इति महत्त्वपूर्णः विषयः। भगवान् सर्वत्र अस्ति, तर्हि भगवतः अंशः क्षेत्रज्ञरूपेण बन्धिस्तः एतस्मिन् मन्दिरे। एतद् मन्दिरमपि, एतदपि मन्दिरं। तत्र तस्य पूजनं, चिन्तनं नित्यम् अत्रापि शक्यमस्ति। तस्य कृते कुत्रापि मन्दिरमेव गन्तव्यमिति नास्ति, किन्तु न गन्तव्यमिति अपि नास्ति। सगुणरूपं सर्वमेतत्
चिन्तनम् अशक्यम्। अतः सगुणरूपस्य चिन्तनं पूजा इति अपि अयोग्या नास्ति, योग्या एव। मन्दिरं गच्छामः, प्रतिदिनं पूजां कुर्मः, तत्र सर्वं कुर्मः, तेन किं भवति, तेन एव अस्माकं एतस्य मन्दिरस्यापि किं वदामि, अनुशासनं भवति। शिस्त लागणे शरीराला, आणि त्यामुळे शरीरातील आतल्या बुद्धीची उन्नती एतदपि महत्त्वपूर्णमस्ति। तदर्थम् एताः सर्वाः क्रियाः, एषः भावः महत्त्वपूर्णः। तर्हि तेन वारिं यदि गच्छामः, केचन जनाः पृष्टवन्तः वारिं किमर्थं गच्छामः, पण्ढरपुरवारी अस्ति, तत्र तत्र किमर्थं गच्छामः, कः लाभः, हानिः एव अस्ति, सर्वत्र सम्मर्दः भवति, तत्र यातायातं विस्क्लितं भवति, एतत् सर्वं कः लाभः इति जनाः पृच्छन्ति, केचन जनाः। किन्तु तत्र किमर्थं गच्छामः, तर्हि अस्माकं यद् मनः अस्ति तद् बहु चञ्चलमस्ति, स्थिरता अशक्या, सर्वेषां कृते अशक्या एव स्थिरता। तस्य बुद्धेः भगवता सह योजनं कर्तुं बुद्धेः स्थिरता आवश्यकी, मनसः स्थिरता अपि आवश्यकी, इन्द्रियाणां विषये इन्द्रियाणां नियन्त्रणम् आवश्यकम्। एतत् सर्वं कर्तुं प्रथमम् एतत् सर्वम् आवश्यकम्। अष्टाङ्गयोगः अस्ति, योगदिनम् इदानीम् अभवत्। तर्हि अष्टाङ्गयोगे किं किम् अस्ति, केवलं शरीरक्रिया इति नास्ति, तत् एकम् अङ्गम् अस्ति। केचन जनाः अस्माकं योगस्य इदानीं सर्वत्र प्रचारः जातः, जगति सर्वे अनुसरन्ति, किन्तु तत्र यदि वयम् अस्माकं यदस्ति तत् विपरीतं कृत्वा ते अस्मान् पाठयन्ति। अतः किं भवति, ते वदन्ति योग इत्युक्ते प्रथमं योग इत्युक्ते योगा कुर्वन्ति। योगा नास्ति, योगः इति अस्ति, योग। तर्हि जनाः वदन्ति योगा करोति, मी योगा करतो। योगा काय मूर्ख करतो, योगा हा इंग्लिश भाषेचा दुर्दैव आहे, इंग्लिश भाषेचा कमीपणा येतो, कारण इंग्लिश भाषेला योग आणि योगा असं वेगळं लिहिता येत नाही। ते वायोजी आणि वायोजीए दोन्हीचा उच्चार योगही होतो आणि योगाही होतो, ते योगा करतात। हा इंग्लिश भाषेचा दोष आहे, पण संस्कृतमध्ये तसं नाही आहे ना, आणि हा मूळ शब्द संस्कृत आहे। युज धातु घय प्रत्ययः योग इति प्रातिपदिकं, पुल्लिङ्गे योगः। तर्हि संस्कृते यदि वदामः तर्हि अहं योगं करोमि, योगः अस्ति, अहं योगं करोमि। आणि मराठीमध्ये यदि वदामः तर्हि योग करतो, योगा करतो नाही, आणि तेच असं विपरीत करून आलं की ते योगा होतो त्याचा। यथा हरे रामा हरे कृष्णा रामा इति नास्ति, हरे संबोधनं किं वदामः, राम इति प्रातिपदिकं, कृष्ण इति प्रातिपदिकं, हरे हे हरि संबोधनमस्ति। अतः हरे राम हरे कृष्ण, हरे रामा हरे कृष्ण, रामा वदति इति न, रामः वदति, कृष्णा बोलतो असे कृष्णः वदति, तादृशं विपरीतं भवति। मूलं संस्कृतं नास्ति, अतः संस्कृतस्य अध्ययनम् आवश्यकं, मूलमस्ति। यतः सर्वं संस्कृततः एतत् सर्वम् आगतम्, अतः मूलं संस्कृतं किमस्ति एतत् महत्त्वपूर्णमस्ति। डॉक्टर रामचन्द्रशिधे वदति अतः राम अयोग्यं नास्ति वा योगा अयोग्यं नास्ति, तर्हि तत्र व्युत्पत्तिः अस्ति शब्दस्य, तेन तत् योग्यं, किं योग्यं किम् अयोग्यम् इति तत्र पाणिनिमहोदयः अस्ति, प्रमाणं तत्र अस्ति, तदा तेन वयं वक्तुं शक्नुमः। अस्तु, तर्हि विषयान्तरम् अभवत्, किन्तु तादृशं भवति। तर्हि योग पुनः शब्दतः एव परिवर्तनं भवति। तर्हि योग अस्ति, पुनः तत्र अष्टाङ्गयोगः अस्ति। ते वदन्ति केवलं ब्रीदिङ्ग् एक्सर्सैजेस्, तो योगं केवलं ब्रीदिङ्ग् एक्सर्सैजेस् इति अनुवादः शक्यः नास्ति। ते अनुवादं कुर्वन्ति, ब्रीदिङ्ग् एक्सर्सैजेस्, ब्रीदिङ्ग् एक्सर्सैजेस् सन्ति तत्र, किन्तु तदेव नास्ति, तत् अधिकमस्ति, योगे अधिकमस्ति। ब्रीदिङ्ग् एक्सर्सैजेस् तु अस्ति एव, तत् केवलम् एकः अङ्गः अस्ति, तदस्ति अपि पुनः प्राणायामः इति केवलं ब्रीदिङ्ग् एक्सर्सैजेस् नास्ति। ब्रीदिङ्ग् एक्सर्सैजेस् वदामः चेत् इन्स्पिरेशन् एक्स्पिरेशन्, इन्स्पिरेटरी होल्ड् एतत् सर्वं ब्रीदिङ्ग् एक्सर्सैस् मध्ये आगच्छति, तदपि आवश्यकमस्ति, किन्तु तद्
तत् एतत् केवलं तद् नास्ति, ततः बहु अधिकम् अस्ति। प्राणायाम इत्युक्ते शरीरे यत् अस्माकं यद् आवश्यकम् अस्ति तत् तस्य नियन्त्रणं बहु महत्त्वपूर्णमस्ति। पुनः तत् नियन्त्रणं तत्रैव यदि वयम् अस्माकम् अवधानं दद्मः तर्हि मनसा अत्र तत्र अवधानं भवति, तत् न भवति। मनसा एकाग्रतां प्राप्तुमपि तस्य उपयोगः भवति। न केवलं ब्रीदिंग एक्सरसाइजेस, अपि तु मनसा तत्र स्थिरता आनेतुमपि तस्य लाभः भवति। तद् भिन्नमस्ति। तत्र यदि वयं केवलम् अनुलोम विलोम वा दीर्घश्वसनं वा एतत् सर्वं कुर्मः प्राणायाम विषये, भस्त्रिका वा तादृशं यदि वयं सर्वं कुर्मः, तत्र किमस्ति, तत्र अस्माकं ध्यानं केवलं श्वासे अस्ति। श्वासे ध्यानं कृत्वा तद् वयं कुर्मः, तेन किं भवति, मनसः अत्र तत्र भ्रमणं स्थगनं भ्रमणं न भवति। अन्यथा मनः अत्र धावति तत्र धावति, सर्वत्र विषयाणां पृष्ठतः धावति, तद् न भवति। मनसा नियन्त्रणं प्राप्तुं तद् आवश्यकम् इति बहु अधिकमस्ति। न केवलं ब्रीदिंग एक्सरसैज, अनुवादं कृत्वा केवलं तादृशं वदन्ति। पुनः तदेव नास्ति, केवलं प्राणायाम इति अपि नास्ति, तदेकम् 1/8 अस्ति तत्। तर्हि प्रथमं किम् अस्ति, शरीरस्य एतत् सर्वं प्रथमं शरीरम् इति मन्दिरम् अहं वदन् अस्मि। शरीरं क्षेत्रम् इति मन्दिरं, क्षेत्रज्ञ इति मूर्ति। अत्र मूर्ति इत्युक्ते सगुण न निर्गुणमूर्ति, निर्गुणरूपेण तदेव अस्माकं शरीरे स्थितमस्ति। भगवतः अंशः एव स्थितः, तदेव भगवान् एव एतस्मिन् मन्दिरे अस्ति। तर्हि तद् मन्दिरस्य पावित्र्यं कथं रक्षणीयं, ते पावित्र्यं रक्षयितुं तत्र किम् आवश्यकमस्ति, एतत् सर्वं योग प्रथमं तु यम नियम इति अङ्गद्वयमस्ति। तत्र एतत् अनुशासनमस्ति शरीरस्य। यम किम्, असत्यम्, अहिंसा, अपरिग्रह, एतत् सर्वम् एते नियमाः प्रथमं। तेन अस्माकं प्रथमं शरीरस्य अनुशासनं भवति, तदावश्यकं। पुनः किं वदामः, सौण्ड् माइण्ड् इन् सौण्ड् बॉडी। तर्हि शरीरं प्रथमं यदि निरोगी अस्ति, तत्र कापि व्याधिः न स्यात्, तेन एव मनः अपि तत्र सम्यक् रीत्या स्थातुं शक्नोति। अन्यथा अत्र वेदना तत्र वेदना तत्र वेदना, तत् शरीरं यदि सम्यक् नास्ति स्वास्थ्यं, तर्हि किमपि शक्यं न भवति। अतः शरीरस्य स्वास्थ्यं रक्षयितुं प्रथमम् एतद् आवश्यकमस्ति, यम नियम। तत्र सर्वं तत्र लिखितमस्ति, तपस्या अस्ति, सर्वमस्ति। अपरिग्रहः, मम कृते एतत्, मम कृते एतत्, मम कृते एतत्, तद् अहं ममता तद् गच्छति। वैराग्यस्य प्रारम्भः तत्र भवति यमनियमे। यमनियम्यं यदस्ति तत्र एव अनुशासनं, वैराग्यं तत्र एव भवति प्रारम्भः। अनन्तरं तत्र शरीरस्य स्वास्थ्यार्थं योगसाधना, किं वदामि, आसनानि सन्ति। आसनमिति एकः एव अङ्गः, न केवलं पूर्णं योगः। योगदिने सर्वं तदेव दर्शयन्ति, चिन्तयन्ति एषः एव योगः। तत्र भिन्नानि किम् आसनानि सन्ति, तदेकम् अङ्गमस्ति। तेन पुनः शरीरस्य स्वास्थ्यं, शरीरस्य लवचिकता भवति। तेन शरीरं कथं तत्र अन्यथा किं भवति, तत्र रिजिडिटी आगच्छति शरीरस्य। तत् सर्वं यदि आसनेन किं भवति, आसनैः तत्र सम्यक् रीत्या शरीरस्य चलनं वलनं सम्यक् भवति। तत्र प्रत्येकं यः जोडः अस्ति, जॉइंट, तत्सर्वं पुनः स्नायूनाम् अनुशासनं भवति। तेन शरीरस्वास्थ्यं प्रथमं भवति। प्राणायामेन पुनः शरीरस्वास्थ्यमपि भवति। तत्र यकृत् फुफ्फुसस्य कार्यं, हृदयस्य कार्यं सम्यक् भवति, तत्तु भवति एव, किन्तु तत् केवलं न, तेन पुनः मनसः स्वास्थ्यमपि भवति, मनसः नियन्त्रणं भवति, स्थिरता भवति, बुद्धेः स्थिरता भवति। एतत् कृत्वा एतत्तु केवलं 50% योगः अस्ति, 50% एव अस्ति। 4 अङ्गानि, यम नियम आसन प्राणायाम। अनन्तरं बहु महत्त्वपूर्णमस्ति, किमर्थम् एतत् करणीयं, तर्हि स्वचित्तं भगवता सह किञ्चित् कालपर्यन्तं तु
तस्य तेन सह युक्ता करणीया बुद्धिः युक्ता करणीया अस्ति। तदर्थम् अनन्तरं प्रत्याहार, ध्यान, धारणा, अनन्तरं समाधि इति तु PhD अन्तिमा स्थितिः अस्ति समाधि। तावत्पर्यन्तं शिक्षणस्य अन्तं, योगस्य अन्तमस्ति। चित्तवृद्धिः निरोधनं। तर्हि चित्तं तथा वृत्तिः तस्य निरोधनम् अनुशासनं कर्तुं योगः अस्ति। न केवलं शरीरक्रिया वा श्वसनक्रिया, तत्तु अस्ति, तत् अङ्गद्वयमस्ति, तदस्ति एव, किन्तु तदेव केवलं नास्ति। तत्र अष्टाङ्गयोगः अस्ति, अष्टाङ्गानि सन्ति। तर्हि तेन शरीरस्य सर्वं सम्यक् भूत्वा अनन्तरं एतत् ध्यान प्रथममेव जनाः ध्यानं कुर्वन्ति। तर्हि तत् ते मराठीत जरा विरोधाने म्हणायचं तर ते नुसतं ध्यान दिसतं, ते प्रत्यक्ष ध्यान लागत नाही. कारण आधी काहीच नाही, शरीराला व्याधी इकडे आहे तिकडे आहे, इकडे कान दुखतंय, नाक दुखतंय, डोळे दुखतायत, काही ना काहीतरी दुखतंय. ते ध्यान शक्य आहे का? पुन्हा मनाचं स्थिरता नाही, मन इकडे तिकडे भरकटतंय आणि नुसतं असे बसलेत. भगवता पुरता केवलम मंदिरात बसून असं नुसते बसलेत. पण ते आधी ही सगळी जी बैठक केली नाही पूर्ण, डायरेक्ट नुसतं ध्यानावरती गेले तर ते अशक्य आहे, शक्यच नाही होत. त्याच्यासाठी हे सगळं पहिल्यांदा शरीर उत्तम झालं पाहिजे. स्वास्थ्य रक्षणम अधिकम आवश्यकम. मनसा स्वास्थ्यम, शरीरस्य स्वास्थ्यम सर्वं कृत्वा अनंतरम ध्यानं कुर्मः. हा प्रथममेव PhD ला पहिल्या शाळेत प्रवेश दिलेल्या पहिलीलाच PhD चा अभ्यासक्रम ठेवला, किंवा MCOMचा, MSc चा, MA चा अभ्यासक्रम पहिल्याच वर्षी ठेवला. शाळेतला पहिलीत पोरगा आता ऍडमिशन घेते आणि त्याला डायरेक्ट तुम्ही अष्टाध्यायी शिकवायला लागले सूत्ररूप, तर ते कसं चालणार आहे? तर त्याला पहिल्यांदा एक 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 त्याची स्टेप्स नेऊन त्याला एक या लेवलला आल्यानंतर मग ध्यान, मग धारणा, मग समाधी, या लेवलपर्यंत जायला पाहिजे. अहम सर्वं गच्छामि इति न, किंतु अहम जानामि. अहं वदामि यथा अहं वदामि तथा कुर्वन्तु, यथा अहं करोमि तथा मा कुर्वन्तु. अस्तु, विनोदेन वदामि. तर्हि एतत् सर्वमस्ति योगस्य विषये. तथा एतत् सर्वं कृत्वा किम् अस्ति तत्र, तत् एतत् सर्वं बुद्धेः स्थिरता. अतः एते षष्ठे अध्याये एतत् सर्वम् उक्तमस्ति. षष्ठः अध्यायः पतञ्जलियोगस्य विषये आगतः. किमर्थम् आगतः? एतेन कारणेन आगतः. तत्र बुद्धेः स्थिरता करणीया, ध्यान आवश्यकं. तर्हि ध्यान आवश्यकम् अस्ति, तर्हि ध्यानार्थं किम् आवश्यकं? शरीरं सम्यक् नास्ति तर्हि किं ध्यानस्य किम्? अतः प्रथमं यम नियम अनुशासनम्, अनन्तरं आसनं, स्थिरता. प्रथमं शरीरस्य स्थिरता आवश्यकी. आसनम् इत्युक्ते स्थिरता अस्ति. एकैकं किं पोजिशन् स्वीकृत्वा, एकैकम् आसनस्य स्थितिं स्वीकृत्य स्थिरता आनीतव्या. काही क्षण आपण त्या आसनात बसतो, ती स्थिरता येणं शरीराला, मग मनाला. आधी शरीराला स्थिरता नाही, शरीर हलतंय सारखं, तर ते शरीराला स्थिरता, मग मनाला स्थिरता. त्यासाठी हे सगळं क्रमाने जायचं आहे, आणि ते क्रम हा अपि महत्त्वपूर्णः. तेन एव एतत् सर्वं शक्यमस्ति. अतः प्रथमं भगवान् वदति यत् प्रथमम् एतत् सर्वं प्रथमकक्षायां किं? प्रथमकक्षायां मार्गद्वयम्. एकं तु यत् कर्म भवान् प्रथमं कर्म करोतु, किमपि वा भक्ति करोतु. भक्ति इति कर्म एव. भक्ति कर्म करोतु इत्युक्ते प्रथमम् उक्तमस्ति किल, भगवान् तत्र अस्ति, सर्वत्र भगवान् अस्ति, भगवान् सर्वं करोति, भगवान् एव सर्वेषां कृते अस्ति, तेन एव सर्वं, तस्या एव कृपा. एतत् सर्वं चिन्तनम् आदौ करोतु, आवश्यकमेव. प्रथमकक्षायां प्रवेशः अस्ति सः. तदर्थम् एतत् सर्वं प्रतिदिनं पूजा, प्रतिदिनं मन्दिरं प्रति दर्शनं सर्वम् आवश्यकम्, अत्यावश्यकं. तेन प्रथमं तु बुद्धेः शनैः शनैः प्रथमकक्षायां प्रवेशः अस्ति एषः. तदर्थम् एतत् सर्वं कृत्वा अनन्तरम् एकः मार्गः एषः अपि अस्ति. पुनः द्वितीयः मार्गः अस्ति कर्ममार्गः. तर्हि कर्म करोतु. यत् कर्म, प्रथमं तु कर्म करोतु, अनन्तरं कर्मयोगस्य विषये चिन्तनं करोतु. तर्हि एकैकं कक्षाम् अग्रे अग्रे गत्वा अनन्तरं कर्मयोगः आचरणीयः. अन्तिमं तु किं करणीयं? सर्वम् एतन् कृत्वा किं भवति? अन्तिमा स्थितिः का अस्ति? ज्ञानप्राप्तिः भवति. केचन जनाः
प्रारम्भिकतः अपि ज्ञानमार्गेण एव गच्छन्ति। ज्ञानमार्गेण इत्युक्ते संसारं त्यक्त्वा ऋषि ऋषेः समीपं उपविश्य तत्र केवलम् उपदेशमार्गेण ज्ञानमार्गेण चिन्तनमार्गेण अपि कर्तुं शक्नुवन्ति। सः अस्ति ज्ञानमार्गः। द्वितीयः मार्गः अस्ति यत् कर्म मया कृते दत्तमस्ति किल, मया तत् करणीयम्। एतत् सर्वम् अहं वैद्यः, वैद्यस्य कार्यं मया करणीयम्। अहं शिक्षकः, शिक्षकस्य कार्यं मया करणीयम्। अहं सैनिकः, देशस्य रक्षणस्य कार्यं मम कृते अस्ति। वा अहं व्यावसायिकः, तदपि आवश्यकमस्ति, व्यवसायः अपि आवश्यकः, आपणिकः अपि आवश्यकः। तर्हि प्रामाणिकमार्गेण अहं कार्यं करोमि इति महत्त्वपूर्णमस्ति। तर्हि यत् नियतं कर्म तत् केवलं कृत्वा कृत्वा फलाशां त्यक्त्वा निष्कामकर्मयोगं प्रति गच्छामः, तेन अपि बुद्धेः स्थिरता भवति। तृतीयः मार्गः अस्ति, एतत् कर्म तु करणीयमेव, किन्तु तस्मिन्नेव समये भक्तिः अपि एकः मार्गः। तर्हि भक्त्या इत्युक्ते नित्यं भगवतः चिन्तनम् इति भक्तिः। तर्हि स्वस्य कर्म कुर्वन् अपि तत्र अपि ब्रह्मार्पणं ब्रह्म हवि ब्रह्माग्नौ तेन गन्तव्यम्। एतत् सर्वं ब्रह्म एव सर्वं सर्वत्र इति चिन्तनं कृत्वा यज्ञरूपेण ब्रह्मयज्ञरूपेण सर्वं करणीयम् इति महत्त्वपूर्णमस्ति। तत् केवलं भगवान् वदति, ब्रह्मार्पणं ब्रह्म हवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना। एतत् श्लोकस्य अर्थः एव एषः कि यद्यदहं करोमि, न केवलं मन्दिरं गत्वा भजनं कीर्तनं करोति इति न, यद्यत् कर्म मम कृते भगवता दत्तमस्ति तत् कर्म यद्यत् कर्म अहं करोमि तस्मिन् कर्मणि नित्यम् अहं भगवता स्मरणं करोमि। भगवता एव एतद् यत् कर्म अस्ति तद् ब्रह्म एव, तत् यज्ञः इति ब्रह्म एव। तर्हि तत्र तस्य देवता ब्रह्म एव। यः ददाति करोति सः अपि ब्रह्म। इत्युक्ते मम शरीरं मम मन्दिरम्, अन्ते मम मन्दिरस्य अन्तः अपि ब्रह्मतत्त्वमेव, अतः ब्रह्म एव। तर्हि यः यज्ञं करोति सः अपि ब्रह्म, यस्य कृते करोति सः अपि ब्रह्म, तत्र तस्य यस्य आहुतिः ददाति तदपि ब्रह्म। एतत् सर्वं ब्रह्मार्पणबुद्ध्या ब्रह्म, सर्वं ब्रह्ममयं यदि भवति तत् तादृशं चिन्तनं कृत्वा सर्वं ब्रह्मार्पणं सर्वं ब्रह्म एव, तर्हि ब्रह्म एव भवति। तादृशं कर्म कृत्वा तादृशं कर्मयोगः कर्मयज्ञः आचरणीयः इति भगवता कथनम्। एतेन मार्गेण भक्तिमार्गः इत्युक्ते सः एव, भक्ति यत्र अस्ति सः भक्तिमार्गः। तर्हि तादृशं कृत्वा अन्तिमा स्थितिः अस्ति किं, निष्ठा। निष्ठा इत्युक्ते अन्तिमा स्थितिः। तर्हि तत्र निष्ठाद्वयमेव उक्तमस्ति। तत्र तृतीय अध्याये उक्तमस्ति, लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम्। अत्र द्वयमेव उक्तमस्ति, भक्ति इति न उक्तमस्ति। तर्हि अन्तिमा स्थितिः का अस्ति, भक्ति इति मार्गः। कर्म इति भक्ति इत्युक्ते कर्म एव, कर्मयोगः इति एव भक्ति। भक्त्या कृतं कर्म इति भक्तियोगः आणि कर्मयोगः अपि, तत्र भेदः एव नास्ति। तर्हि तत् कृत्वा अन्तिमा स्थितिः यदस्ति एतत् साध्यावस्था। साध्यावस्थायां यद् प्राप्तमस्ति तद् ज्ञानं, साध्यावस्थायां ज्ञानमपि अस्ति, तथा अनन्तरं योगः इति अपि अस्ति। योगः इत्युक्ते कर्मयोगः। तत् किं करणीयं, तर्हि मम कृते एतादृशं सर्वं ज्ञानं तु जातमस्ति, इदानीं मया किं करणीयं, मम कृते किमपि आवश्यकं नास्ति इदानीम् इति। मम कृते इत्युक्ते रामचन्द्रसिद्धमहोदयस्य न वदामि, एतद् येन प्राप्तमस्ति तस्य कृते वदामि। तस्य कृते इति इदानीं सर्वं प्राप्तमस्ति, अवाप्तव्यं किमपि नास्ति, न प्राप्तम् इति अपि नास्ति। तदा किं करणीयं, तदापि तेन कर्मयोगः आचरणीयः इति तृतीय अध्याये अस्ति। तर्हि तेन कर्मयोगः आचरणीयः, स्वस्य कृते न आवश्यकं, तथापि समाजस्य कृते लोकानां कृते आवश्यकमस्ति, तत् करणीयमेव। तर्हि तेनापि कर्मयोगः आचरणीयः इति भगवता कथनं तृतीय अध्याये चतुर्थे अध्याये एतत् सर्वमस्ति। अनन्तरम् एतत् सर्वं 15 अध्यायपर्यन्तम्। अतः ज्ञानमूलकं भक्तिप्रधानः कर्मयोगः इति एव विषयः आदौ, अतः पासून अन्तपर्यन्तम्।
तर एतत् सर्वं पञ्चदशोऽध्यायपर्यन्तं ज्ञानविज्ञानविषये सर्वम् उक्तम्। अनन्तरं तस्य स्वरूपं पञ्चदशोऽध्यायपर्यन्तं वयं भगवतः मूलं यथार्थं स्वरूपं ज्ञातुं शक्नुमः। कथमस्ति भगवतः स्वरूपं तदा पुनः एतत् सर्वं क्षेत्र यद् ब्रह्म बाह्यसृष्टिमध्ये निर्जीवसृष्टिमध्ये दृश्यते तदेव शरीरे क्षेत्रक्षेत्रज्ञरूपेण क्षेत्रक्षेत्रज्ञविचारः तृतीये त्रयोदशे अध्याये। पञ्चदशोऽध्याये तस्य किं समानमेव इति वक्तुं समन्वयः इति तत्र क्षेत्रक्षेत्रज्ञविचारः तथा क्षराक्षरविचारः निर्जीवसृष्टिमध्ये भिन्नः नास्ति। यत् तत्त्वं मूलतत्त्वम् अत्र क्षेत्रज्ञरूपेण अस्ति तदेव मूलतत्त्वं प्रत्येकं विश्वस्य प्रत्येकं वस्तोः अन्तः वस्तु वस्तुनः अन्तः तदेव मूलतत्त्वमस्ति इति एव विचारः तत्र न भिन्नः इति पञ्चदशोऽध्याये वदति। अहमेव सर्वत्र अस्मि सर्वत्र यद्यत् सर्वं पृथ्वी मध्ये दृश्यते पृथिव्याः स्थिरतापि मत्कारणेन एव अस्ति। तर्हि तत्र पृथ्वीमध्ये यद् यद् वनस्पतेः निर्माणं सर्वम् अहमेव करोमि। अहमेव तस्य पाचनमपि करोमि। शरीरे वैश्वानरं भूत्वा अहमेव पचनं करोमि। हाइड्रोक्लोरिक एसिड एंड अदर सर्वं यद् यत् पाचकद्रव्याणि सन्ति तत्र पैंक्रियाटिक ज्यूस एतत् सर्वं स्वादुपिण्डतः आगतः यकृतः आगतः लिवर जठरतः आगतः ये सर्वे रसाः रसायनानि यानि रसायनानि तानि सर्वाणि मया एव निर्मितानि। अहमेव तत् सर्वम् अहमेव पचनं करोमि अहमेव खादनं करोमि पचनं करोमि वृद्धिं करोमि पोषणमपि अहमेव सर्वं करोमि इति भगवता मम इत्युक्ते भगवता स्वरूपम् उक्त्वा पञ्चदशोऽध्यायस्य समापनम् अभवत्। पुनः एतत् सर्वं भगवान् एव सर्वत्र अस्ति तर्हि विविधता कथं दृश्यते तदर्थं चतुर्दशे अध्याये उक्तमस्ति एतत् सर्वं गुणत्रयविभागयोगः। तर्हि विविधता तत्र गुणाः सन्ति भिन्नाः तेषां मिश्रणेन एतत् सर्वं दृश्यते इति चतुर्दशे अध्याये सत्त्वरजतम। तर्हि प्रत्येकं पुनः प्रकृत्याधीनः अस्ति प्रत्येकं जीवः प्रकृत्याधीनः अस्ति। अतः किञ्चित् भिन्नः विषयः आगच्छति। कोऽपि अत्र किं चोरः अस्ति वा दुर्जनः अस्ति स अपि वदेत् अरे अहं कथम् अहम् एतत् सर्वं करोमि चौर्यं करोमि एतत् सर्वं मम दोषः नास्ति सर्वं प्रकृति एव कारयति। अहं मम प्रकृत्या एव मम शरीरे तमोगुणस्य आधिक्यं निर्मितमस्ति मम दोषः कुत्र। अतः अहं चौर्यं करोमि हत्यां करोमि। अस्माकं ये प्रियजनाः सन्ति ते अपि तादृशं वक्तुं शक्नुवन्ति। राउतः वा तादृशः नवाब फलिकः राउतः केजरीवालः ते अपि वक्तुं शक्नुवन्ति अरे मम दोषः नास्ति मम शरीरे प्रकृतिः एव सर्वं कारयति एतत् सर्वं प्रकृत्या कारणेन मम शरीरे तमोगुणस्य आधिक्यम् अस्ति अतः एतत् सर्वं भवति मम दोषः नास्ति। अहं किम् उपभोक्ता केवलम् उपद्रष्टा अनुमन्ता च भक्ता भोर्ता महेश्वरः इति त्रयोदश अध्याये उक्तमस्ति। तर्हि अधीनः अहम् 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 इत्युक्ते मम शरीरे क्षेत्रज्ञः यदस्ति स अधीनः स्वबन्धिस्तः तस्य दोषः एव नास्ति इति ते अपि वक्तुं शक्नुवन्ति किल। तदर्थम् आत्मस्वातन्त्र्यम् अस्ति वा न तदर्थम् एतदपि महत्त्वपूर्णम् उक्तमस्ति। आत्मस्वातन्त्र्यम् अस्ति उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव यात्मनो बन्धुर् आत्मैव रिपुरात्मनः इति षष्ठेऽध्याये उक्तमस्ति। कथम् एतत् सर्वं तत्र आत्मबन्धिस्तः यद् अस्ति ब्रह्मतत्त्वं तत् प्रेरयति नित्यं। तत्र सत्सद्विवेकबुद्धिः अस्ति स सत्त्वगुणस्य उत्कर्षाय प्रेरयति। तस्य सर्वाणि गुणानि तत्र एव सन्ति प्रत्येकं शरीरे अस्ति किन्तु कस्य आधिक्यं करणीयम् इति कस्य किञ्चित् न्यूनता करणीया इति स्वस्य हस्ते अस्ति।
तर्हि तत्र प्रेरणा अस्ति। यद्यपि सः स्वयं किमपि न करोति, तस्य यथा सूर्यः स्वयं किमपि न करोति, किन्तु सूर्यः यदा उदेति उदेति अपि न गच्छति अपि सः तत्रैव अस्ति, किन्तु तस्य आगमनेन तत्र प्रकाशः भवति, तेन सर्वं भवति। तथैव अत्र प्रकाशः एव, सः प्रकाशयति सर्वं, सर्वं क्षेत्रं प्रकाशयति। किन्तु यदि मनः बुद्धिः अपरा प्रकृतिमध्ये यद्यत् सर्वम् अस्ति, ते न शृण्वन्ति, ते केवलं एतस्य विषये विषयान् पृष्ठतः मनः यदि धावति, बुद्धिः अपि धावति, तदा किं भवति? तत् सर्वं तेन एव तत्र परिवर्तनं दृश्यते। अतः तत्र भेदद्वयमस्ति। अत्रापि ये अततायिनः सन्ति, ते अपि सर्वं कुर्वन्ति, तेषां कृते अपि तपः तु आवश्यकः अस्ति, ते कार्यमपि बहु अधिकं कुर्वन्ति। पश्यन्तु, यत् पहल्गां मध्ये आतङ्क्य अत्याचारं कृत्वा तेषां जीवनं सुखीकरम् अस्ति वा? तेषां कृते अपि तपस्या तु अस्ति एव। प्रथमम् एतत् कथं करणीयं, कुत्र कुत्र वने तत्र भ्रमणं कुर्वन्ति, एतत् सर्वं तेषां कृते तपः तु अस्ति। तेषां कृते अपि बुद्धिः अपि अस्ति, बुद्धेः चालना अपि करणीया अस्ति तैः। तस्य एतत् किम् एतस्य यशः प्राप्तुं चिन्तनम् आवश्यकमस्ति, नियोजनम् आवश्यकमस्ति, पूर्वनियोजनम् आवश्यकमस्ति, पूर्णनियोजनमपि आवश्यकमस्ति। रेण्डम्लि न कर्तुं शक्नुवन्ति ते। तदर्थं तेषां कृते बुद्धिः अपि अस्ति, तेषां कृते प्रयत्नः अपि अस्ति, तपः अपि अस्ति अधिकः, ज्ञानमपि अस्ति तेषां। ज्ञानम् इत्युक्ते इन्फर्मेशन् इति अर्थे। विपरीतं ज्ञानमपि अस्ति। ज्ञानम् इत्युक्ते भगवतः चिन्तनं, तेषां चिन्तनं भिन्नम् अस्ति। भगवतः कः, भगवतः मूलस्वरूपं ते अपि चिन्तयन्ति, किन्तु विपरीतं चिन्तयन्ति। एतत् सर्वम् अस्ति। तर्हि तस्य एतत् सर्वम् अतः अग्रिमे अध्याये किमर्थम् ईदृशं दृश्यते सर्वम्? अतः तत्र शास्त्रेण उक्तम् इति भिन्नमस्ति, यत् अशास्त्रीयमस्ति तदपि भिन्नम् इति विषये अतः अग्रे आगच्छति। पुनः तदनन्तरम् ईदृशी भिन्नता किमर्थं दृश्यते? तर्हि तेषां तत्रापि सात्विक रज तम इति त्रयोः गुणाः सन्ति। तर्हि श्रद्धा अपि तामसी अस्ति, तामसी श्रद्धा। तर्हि तत्रापि अतः केवलं त्रिगुणात्मकं न, अतः एषः अध्यायः आगच्छति। अत्र प्रकारद्वयमपि अस्ति इति कृत्वा आसुरी सम्पत्ति तथा दैवी सम्पत्ति, दैवी सम्पत् तथा आसुरी सम्पत् भिन्ना का भिन्नता इति वक्तुम् एषः षोडशः अध्यायः आगतः। अन्यथा 14 अध्याये केवलं यद् उक्तमस्ति तत्र सर्वं प्रकृत्याधीनः क्षेत्रज्ञः इति सर्वम् उक्तमस्ति। तर्हि क्षेत्रज्ञः यदा बन्दिस्तः भवति, यथा बाष्पमस्ति, प्रेशर् कुकर्, प्रतिदिनं वयं पचामः, किं कुर्मः? प्रेशर् कुकर् मध्ये किं कुर्मः? तद् दाल् वा तण्डुलः अस्ति, तस्य पचनं कथं कुर्मः? तर्हि तत्र यद् प्रथमं बाष्पीभवनं भवति, बाष्पः आगच्छति, बाष्पः स्वयं प्रथमं किमपि न करोति, किन्तु यदा बन्दिस्तः भवति, बन्दिस्तः यदा भवति, तदा तस्य प्रेशर् दाबः वर्धितः भवति, तदा एव पचनक्रिया करोति। नुसतं पाण्याचं वाफ, त्यातला प्रेशर नसतं, काही नसतं, कळणार पण नाही। परंतु ते ज्या वेळेला बंद केलं जातं त्यावेळेला त्या बाष्पीभवनाने कुकरमध्ये आपण बघतो, पूर्वीची गाडीची वाफेची इंजिन होती रेल्वेला, तिथे सुद्धा या वाफेच्या कोंडलेल्या दाबामुळे रेल्वे धावत असे, तादृशं भवति स्म। नमस्कार सायन्स शुभाशयः, धन्यवाद। क्षम्यताम्। तर्हि तेन एतत् सर्वं तत्र आत्मस्वातन्त्र्यमस्ति। यः बन्दिस्तः अस्ति
स प्रेरयति सत्त्वगुणस्य उत्कर्षः उपयोगः अधिकः करणीयः यद्यपि न्यूनः अस्ति तद् वर्धनीयः प्रत्येकं शरीरे सत्त्वरजतम इति त्रयः गुणाः सन्ति किन्तु तस्य सत्त्वगुणस्य आधिक्यं कृत्वा रजस सत्त्व किम् अभिभूय एकम् अन्यस्य वर्धनम् इति आवश्यकम् सत्त्वरजस्तम इति त्रयः गुणाः तर्हि रजस्तमं स्वाभिभूय सत्त्वं भवति भारत तथा सत्त्व रजस् तथा तर्हि अन्यद्वय गुणद्वयमस्ति तम् अतिक्रम्य यः सत्त्व वा एकः गुणः अस्ति तस्य आधिक्यं करणीयमस्ति तत्र आत्मस्वातन्त्र्यम् अस्ति तर्हि ये तादृशं न कुर्वन्ति ये तमोगुणस्य एव आधिक्यं स्वीकुर्वन्ति ते असुरी सम्पत् तेषाम् असुरी सम्पत् अस्ति सा असुरी सम्पत् आणि ये सत्त्वगुणस्य अधिकं कुर्वन्ति ते तेषां दैवी सम्पत् अतः दैवी सम्पत् तथा असुरी सम्पत् इति विषय प्रकारद्वयं वर्णितः अस्ति अतः एषः अध्यायः आगतः अन्यथा 14 अध्याये तु उक्तमस्ति सर्वं विविधता किमर्थं दृश्यते सत्त्वरजतम इति किन्तु ईदृशाः भेदाः किमर्थं दृश्यन्ते तर्हि सर्वत्र किं भवेत् सर्वे तमोगुणिनः सर्वे सत्त्वगुणिनः वा मिश्रणेन किञ्चित् तादृशी केवलं व्यवस्था दृश्यते किन्तु तत्र परिवर्तनं शक्यमस्ति वा न यत् केवलम् अन्यथा यथा उक्तवान् जनाः वदिष्यन्ति अरे अहं किमपि न करोमि मम दोषः नास्ति एतद् यथा सर्वे जनाः तादृशं वक्तुं शक्नुवन्ति चोरः अपि वक्तुं शक्नोति अरे अहं चौर्यं स्वयं न करोमि भगवान् च कारयति मम शरीरे तमोगुणस्य उत्कर्षः अधिकः अस्ति अतः भगवान् एतदपि अत्र स्पष्टीकरोति यत् तत्र दैवी सम्पदस्ति तेषां वर्तनं कीदृशमस्ति ते सत्त्वगुणस्य आधिक्यं तद् कुर्वन्ति प्रयत्नेन कुर्वन्ति तदर्थं सत्त्वगुणस्य तपः तस्य सत्त्वगुणस्य अपि सात्विकतपः सात्विक श्रद्धा एतत् सर्वं 14 अग्रे 17 अध्याये भविष्यति अत्र केवलम् एतत् दैवी तथा असुरी सम्पत् मध्ये भेदः उक्तः अस्ति तदर्थम् एतत् सर्वं प्रथमं 26 गुणाः उक्ताः यत्र सात्विकगुणस्य सत्त्वगुणस्य आधिक्यम् अस्ति वा ये जनाः येषां समीपे दैवी सम्पत् अस्ति तादृशाः जनाः सत्त्वगुणस्य आधिक्यं कृत्वा कथं तेषां वर्तनं भवति तत्र कति गुणाः सन्ति 26 गुणाः के दृश्यन्ते एतत् सर्वं प्रथमम् उक्तम् अनन्तरम् असुरसम्पत्तिविषये वदति पुनः तत्र दम्भः दर्पः अभिमानः वा तादृशं सर्वं पूर्वं तु बहुत्र सत्त्वगुणस्य आधिक्येन यत् असुरी दैवी सम्पत् भवति तस्य वर्णनं बहुत्र आगतं स्थितप्रज्ञस्य का भाषा तत्रापि आगतम् अनन्तरं त्रिगुणातीत अवस्था का तत्रापि आगतं 12 अध्याये भक्तस्य लक्षणं किं तत्रापि एतत् सर्वम् आगतं ये उत्तमाः जनाः ये सत्त्वगुणीनः जनाः वा येषां दैवी सम्पत् अस्ति तादृशाः जनाः सर्वत्र अधिकं वर्णनं तत्र आसीत् किन्तु असुरी सम्पत् जनाः तेषां वर्तनं कथं भवति ये तमोगुणस्य उत्कर्षम् अधिकं कुर्वन्ति ते कथं भवन्ति इति चिन्तनम् आदौ न भवत् विस्तरेण न भवत् अतः एतस्मिन् अध्याये विस्तरेण भवति अत्र 16 अध्याये प्रथमं तदुक्त्वा अनन्तरं एतस्य विषये भगवान् वदन् अस्ति तदा अग्रे द्वौ भूतसर्गौ लोकेऽस्मिन् दैवासुरेव च दैवो विस्तरशः प्रोक्तम् आसुरं पार्थ मे शृणु इति भगवान् स्वयं वदति कि पूर्वं मया विस्तरेण दैवी सम्पद्विषये उक्तमस्ति इदानीम् असुरसम्पत्तिविषये वदामि तर्हि तत्र एकैकं गुणं वदति प्रवृत्तिं च निवृत्तिं च यत्र योग्यं किम् अयोग्यं किं करणीयं किं न करणीयम् इति ते सम्यक् न जानन्ति तेषां शुचता अपि नास्ति वर्तने किमपि ते असत्यमेव सर्वं कुर्वन्ति
पुनः जगतविषये तेषां चिन्तनं किमस्ति, अत्र एतस्य जगतः निर्माता कोऽपि ब्रह्मतत्त्वं वा इति कोऽपि नास्ति, तत्र केवलं एतत् सर्वं गुणात् गुणः इति सर्वं असत्यं। हा, तत्र कोऽपि आधारः एव नास्ति जगते, ईश्वरः नास्ति एव। परस्परं केवलं कामभावनया एतस्य निर्माणम् अभवत् इति अन्यत् कोऽपि हेतुः नास्ति, अतः एतत् सर्वं सर्वत्र काम एव अस्ति इति एव एताम् ईदृशी तेषां दृष्टिः अस्ति। तेन तेषां ते सर्वे अल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिता, ते सर्वं सस्यनाशं कुर्वन्ति, जगतः अपि नाशं कुर्वन्ति। तर्हि पुनः ते किं कुर्वन्ति, काममाश्रित्य, तेषां मनसि केवलं काम अस्ति। पुनः कीदृशं काम, दुष्पुरं काम, तर कामपूर्ति कदापि न भवति तर्हि काम पुनः वर्धते एव, मम कृते एतद् आवश्यकं, प्रथमं 1 रूम् किचन आवश्यकं, तत् प्राप्यते, तर्हि 2 BHK आवश्यकम्, अनन्तरं 3 BHK, अनन्तरं बृहद् गृहं, बंगला, एतत् सर्वम् आवश्यकम्। अन्यथा प्रथमं मारुति, द्विचक्रिका मारुति, आवश्यकम् आवश्यकम् आवश्यकम्, दुष्पुरं काम, सर्वम् आवश्यकं। धनम्, एतद् धनं न पर्याप्तम्, इतोपि आवश्यकम्, इतोपि आवश्यकम्, इतोपि आवश्यकम्, इतोपि कदापि समाप्तं न भवति। तादृशं ते पुनः तदर्थं तेषां किं, ते दंभमपि कुर्वन्ति, ढोंग करतात काहीतरी वेगवेगळं, मद असतो त्याच्यामध्ये, गर्व, मला सगळं मिळालंय, मी सगळं सर्वश्रेष्ठ, अहमेव सर्वम, एतत् सर्वम अस्ति। तेषां अपरिमेया चिंता, त्यामुळे त्यांना चिंता पण भरपूर असतं मिळवण्यासाठी, झोप येत नाही रात्रभर, अरे हा प्रॉफिट, शेअर बाजारात गेलेत, लॉस लॉस झाला, आज झाले, आज गेली झोप उद्या नाही, उद्या परत मी अजून त्याच्यात शेअर बाजारात ते करतो, गुंतवणूक करतो, आणि ते पुन्हा प्रत्येक दिवसाचं जे करतात, प्रतिदिनम, आजच घ्यायचे आजच विकायचे, भरपूर घ्यायचे भरपूर विकायचे, प्रॉफिट मिळवायचा, 10 वेळा प्रॉफिट मिळतो, त्यावेळेला ते खुश होतात, अरे वा, शेअर बाजारात मला काही न करता आज 10,000 रुपये मिळाले, अरे वा वा, आज अजून 10,000 मिळाले, असे 10 दिवस मिळून 1,00,000 रुपये मिळतात, आणि 11व्या दिवशी सगळे, त्यांची इच्छा अजून अजून वाढते, अधिकाधिक गुंतवणूक करतात, आणि एका फटक्यात 2,00,000 निघून जातात। हे त्यामुळे चिंता वाढत राहते, झोप येत नाही, हे सगळं चालूच राहतं। अपरिमेयाम चिंता, हे मिळवण्यासाठी मी काय काय करू आता, आणि ते त्याचा प्रलयाने, म्हणजे शेवट प्रलय हाच आहे, त्याच्यावरती ते उपाश्रित, कामोपभोग परमा, काम इत्युक्ते सर्वं उपभोगस्य कृते एव तदेव परमम् अस्ति इति चिन्तयेत् इति निश्चितं कृतमस्ति। अतः आशापाशशतैः बद्धाः, शते आशापाश सर्वं तत्र अस्ति, शृङ्खला, तेन कामापि क्रोधापि सर्वम् आगच्छति, सर्वं कामभोगार्थमेव एतत् जीवनं, सर्व एतत् तदर्थम्, अर्थसंचयनमपि तदर्थमेव, म्हणून ईडी मागे लागेपर्यंत धन साठवत राहतात, घरामध्ये नोटांच्या ठप्प्या देत राहतात, कारण ते इन्कम टॅक्सला दाखवता येत नाही, अन्य अन्य मार्गाने जे मिळवलेलं असतं, चौर्य मार्गाने किंवा भ्रष्टाचार मार्गाने, ते काही डायरेक्ट कॅश दाखवता येत नाही, कारण तुमचा पगार एवढा आणि तुमच्या घरात एवढे पैसे कसे, हे इन्कम टॅक्स विचारतं, त्यामुळे नोटांच्या थप्प्या, त्याचा वापरही पुन्हा ब्लॅकमध्येच, ब्लॅक मनी, ब्लॅक मार्गानेच वापर, मग ब्लॅक मार्गाने कसाही वापर सुरू होतो, मग त्या पद्धतीने ते सगळं हे दुष्टचक्र चालू राहतं। कामोपभोग परमाम धन धनसंचयनम किम, कामोपभोग परमर्थाम अन्यायेन अर्थसंचयन, हा सगळा अन्यायच करतात ते, अर्थसंचयन, धन मिळवण्यासाठी। अनंतरम किम, इदम अद्य मया लब्धम इदम प्राप्से मनोरथम, आज मला हे मिळालं, उद्या मला अधिक मिळावं, मीच सगळं हे आहे, इदम अस्ति इदम अपि मे भविष्यति पुनर्धनम, मया एषः शत्रू हतः, मला शत्रूच नको कोणी, माझ्या मध्ये येणारा सगळ्यांना उडवून टाकतो, यालाही मारलं त्यालाही मारलं, आणि उद्या त्यालाही मारून टाकीन, ज्यांना नाही त्यांना सगळ्यांना मारीन, मीच बलवान, मीच ईश्वर, मीच सगळं भोगी, अहमेव सर्वम मदः, या
मीच सर्व कर वाटेल तसे करीन, मी यज्ञ मीच करीन, मला वाटेल तसं करीन, यज्ञ मीच करीन, मीच दान देईन, यस्ये मला वाटेल तसे त्याला दान देईन. अमेरिका काय करते सध्या? पाकिस्तानला त्या पद्धतीने दान देऊन अमेरिका उन्मत्तच आहे. अमेरिका नालायकच जगामध्ये सर्वत्र. सगळीकडे स्वतःची जी पूर्वी ग्रामीण भागामध्ये पाटील करायचे, पाटील नावाची एक जमात होती, ती ह्याला त्याच्या विरुद्ध त्याच्या विरुद्ध काड्या करत झुंजवत ठेवायची. तेच अमेरिका करते. स्वार्थ आहे केवलम. अमेरिका काही फार मोठी ग्रेट नाही आहे. ते पण ह्याला त्याच्याबद्दल शस्त्र द्यायची, त्याला त्याच्याकडनं लढवायचं आणि स्वतःचं महत्व वाढवायचं. अहमेव सर्वं करोमि तादृशमेव अस्ति. अमेरिका अपि तादृशी एव, सर्वे तादृशः एव. अस्माकमेव यत् संस्कृती गीतायाम् उक्त वदति, अतः वयमेव सर्वत्र सहिष्णुजनाः. अत्र अन्ये सर्वे स्वार्थे एव सर्वं कुर्वन्ति. प्रेम नास्ति अमेरिकायाः कुत्रापि. पश्यन्तु, तस्य इतिहासं पश्यन्तु. सर्वत्र द्वन्द्वं कारणीयं सर्वत्र. तर्हि तदर्थं पाकिस्तानस्य कृते अपि धनं ददाति. तेषां मनसि एतत् तत्र आततायिनः सन्ति, ते किमपि पापं कुर्वन्ति, एतत् मनसि एव न आगच्छन्ति तेषां. मम कृते किम् आवश्यकम्? अहमेव स्वामी, अहमेव. इदानीम् इरान् मम शत्रु. इराणस्य कृते किमपि आवश्यकं, तदर्थं पाकिस्तानः आवश्यकः. अतः पाकिस्तानस्य कृते सर्वं ददामि. तेन तस्य उपयोगः कुत्रापि कुर्यात् सः. तर्हि तदर्थं केवलं निष्पापी जनानां हत्यां कर्तुमपि तस्य उपयोगः भवेत् भवेत्. मम चिन्ता नास्ति. तादृशं चिन्तनम् अमेरिकादेशस्य अस्ति. एतदपि असुरप्रकृति एव, असुरा एव. तर्हि अहमेव ईश्वरः, अहमेव भोगी, अहमेव सर्वत्र करोमि, मम एव सर्वं सामर्थ्यं तत्र भवेत्. इराणः कोऽपि इराणजनाः ते अपि केऽपि सज्जनाः न सन्ति. तेषां प्रत्येकं मनस्य तेषां मनसि अपि ईदृशम्. अरे, मुस्लिं राष्ट्रसमूहः अस्ति, तेषां किं स्वामित्वं नेतृत्वम् अहमेव करोमि. तदर्थं पाकिस्तानः अपि अग्रे गच्छति. तथैव एते सर्वे मुस्लिं जनानां नेतृत्वम् अहमेव करोमि. अहमेव सर्वत्र, अहमेव स्वामी, अहमेव तादृशम्. अहमेव दास्यामि, अहमेव सर्वं करोमि, अहमेव अणुबां निर्माणं करोमि. अणुबां तस्य सर्वेषां कृते अहं निर्माणं करोमि. सर्वेषाम् इत्युक्ते सर्वेषां जनानां कल्याणार्थं न. तेषां स्वामित्वं मम भवेत्. अतः अत्र कर्मणा पृष्ठतः बुद्धिका महत्त्वपूर्णम् इति भारतदेशः अपि अणुबां निर्माणं करोति, किन्तु किमर्थं? जगतः कल्याणार्थं करोति. अहिंसायाः रक्षणार्थं हिंसां करोति इति भारतदेशः. अस्माकं चिन्तनं तादृशं गीतायाम् अस्ति. किन्तु तेषां चिन्तनं किम् अस्ति? मम कृते अहमेव स्वामी, अहमेव आढ्योऽस्मि, जनवानस्मि, कोऽन्यस्ति सदृशो मया, मया सदृशः कोऽपि नास्ति, अहमेव, अहमेव दास्यामि, अहमेव इति अज्ञानविमोहिताः. एतत् सर्वं मोहजालमस्ति तेषां कृते. काम अस्ति तस्य मोहजालं, तेन मोहजालसमावृताः. तेन चिन्ता अपि अस्ति. इदानीम् इराणदेशस्य चिन्ता तु अस्ति एव. पश्यन्तु, इराणदेशस्य, पाकिस्तान् देशस्य सर्वेषां चिन्ता अनेक चित्तविभ्रान्ता. तेषां चिन्ता अपि अस्ति, तेन चित्तविभ्रान्तमपि भवति सर्वत्र. पुनः ते नित्यं किं तत्र किं सौख्यं भविष्यति वा? अनन्तरं तस्य बांब वर्षाव भवति, तर्हि तेन किं भवति? तर्हि पतन्ति नरके अशुचौ. नरक इत्युक्ते कोऽपि भिन्नः लोकः नास्ति. अत्रैव नरकयातना भविष्यति. नरके अशुचौ नरके पतन्ति इति भगवान् वदति. तादृशं ते असुरजनाः सन्ति. अग्रे गच्छामः. तर्हि एतावत् सर्वम् अभवत्. तेन सङ्कल्पना स्पष्टा जाता इति मन्ये. अग्रे आत्मसंभाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः
मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः. तर्हि तेषां चिन्तनं कीदृशमस्ति? ते आत्मसंभावितः, आत्मना संभावितः, आत्मसंभावितः म्हणजे स्वयं पूजितः. स्वतःचीच पूजा स्वतःच करतात ते फक्त. मीच सगळ्या जगातला श्रेष्ठ, माझीच पूजा स्वतःच, माझ्याशिवाय दुसरा कोण आहे या जगात. म्हणजे तिथे सुद्धा तत्व तर आहेच. अहमपि इदानीं आदौ उक्तवान्, मम शरीरे अपि तत् किमस्ति, क्षेत्रज्ञः ब्रह्म भगवतः अंशः मम शरीरे अस्ति, मम शरीरमेव मन्दिरम् इति अहमपि वदामि, ते अपि वदन्ति, कः भेदः? यदा अहं वदामि, अहम् इत्युक्ते ये दैवी सम्पज्जनाः, अहम् इत्युक्ते रामचन्द्रशिधेन, तर्हि ते किमर्थं यत् वदन्ति? ते अन्येषु शरीरेषु अपि तत् पश्यन्ति. अत्र किं भवति, कः भेदः? ते केवलम् आत्मसम्भावितः, स्वस्य शरीरे यदस्ति तदेव अस्ति ब्रह्मतत्त्वम्, अहं ब्रह्मास्मि इति तस्य विपरीतं चिन्तनं कुर्वन्ति. अहमेव ब्रह्म, स्वयं पूजितः, स्व स्वस्य पूजनमेव ते कुर्वन्ति. अन्यत्र तेषां मनसि न आगच्छति अन्येषां विषयः. तादृशः ते जनाः आत्मसंभाविताः. तर्हि आत्मना संभाविताः इति आत्मसंभाविताः. धनमानमदान्विताः, धनं च मानश्च धनं च मानश्च मदश्च धनमान मदा. धन आहे, मान सन्मान आहे, आणि धनश्च मानश्च मद म्हणजे गर्व, त्याच्यामुळे गर्व, याने ते अन्विताः, संबंधिताः, धनमान मदान्विताः, तादृशाः ते सर्वे जनाः सन्ति. तर्हि तेषां मनसि एतत् सर्वम् अस्ति. स्वतः स्वतःला मोठं मानतात, आत्मसंभावितः, स्वयंपूजितः, स्तब्धाः. स्तब्धा इत्युक्ते धृष्टाः, घमेंडी, स्वतःच्या बद्दल धृष्टः. धृष्टः इत्युक्ते मराठीमध्ये वदामः घमेंड, मी, माझं, महां, तादृशम्. आत्मसंभावितः, स्वयं पूजितः, स्वयं धृष्टः, धनेन मदेन अन्विताः, वित्तमान गर्वसहिताः. ते जनाः दंभेन, ढोंगपणाने, आत्मनो धार्मिकतया ख्यापनेन किं कुर्वन्ति? अविधिपूर्वकम् इत्युक्ते अशास्त्रीयम् नामयज्ञ ही, केवलम नामापुरता यज्ञ. ते सुद्धा करत असतात ना, सगळीकडे यज्ञ करत असतात, सगळं करत असतात, दाखवायला, लोकांना दाखवण्यासाठी असतं, मनापासून नसतं. ते सुद्धा वेगवेगळे वारीला जातील, पंढरपुराच्या हे भजन कीर्तन करतील, पण ते कुठलं फोटो काढतील आधी त्याचा. 5 मिनिटं बसतील, फोटो काढतील, तो फोटो सगळीकडे प्रसिद्ध करतील, मी वारीला गेलो, बस. तादृशः जनः केवलम दंभेन यज्ञं कुर्वन्ति, ढोंगीपणाने, ते दाखवायचं नाही. अविधिपूर्वकम, अशास्त्रीयम, तत्र शास्त्रम किमपि नास्ति. नाम यज्ञे, केवलम नाममात्र यज्ञः, तत्र अधिकं किमपि पावित्र्यम् एतत् सर्वं न कुर्वन्ति. यजन्ते, देवान् पूजयन्ति. तादृशं ते जनाः आत्मसंभाविताः, स्तब्धाः, धनमानमदान्विताः, ते दंभेन अविधिपूर्वकं नामयज्ञैः यजन्ते. मग ते सुद्धा पूजन करोति भगवंताचं, ते सुद्धा मंदिरात जातात, ते मंदिरामध्ये ते पण जातात, ते पण सगळं करतात, पण ते काय दाखवण्यासाठी करतात? ते फक्त फोटो काढून घेतात त्याचा सगळ्याचा, आणि ते दाखवण्यासाठी. तरी अविधिपूर्वकम नामयज्ञैः यजन्ते. अहंकारम, बलम, दर्पम, कामम, क्रोधम संश्रिताः, अवलंबिताः. संश्रिताः इत्युक्ते अवलंबिताः. ते तेन अन्विताः, तेन
तेन किं संश्रिताः इत्युक्ते तेन युक्ताः केन युक्ताः अहंकारम अहंकार अस्ति बलम ते बळ दाखवायला लोकांना नि, निर्बलांवरती दाखवायला दर्पम दर्प गर्व काम क्रोध तेन संश्रिताः माम तेन ते किं कुर्वन्ति ते माम आत्मपरदेहेषु प्रद्विषन्तः अभ्यसूयकाः ते अभ्यसूयका इत्युक्ते असहमानाः भवन्ति इत्युक्ते ते सहमाना न सन्ति ते मला मानतच नाहीत मला मानत नाही मी माझ्यातल्या परमेश्वर मी जो आतमध्ये आहे क्षेत्रज्ञ त्याला मानत नाहीत ते ते त्याला त्यांचं महत्वच नाही त्याचं आणि त्यामुळे ते प्रद्विषंतः खेदयंतः त्याला त्रास देणारे दुःख देणारे आहेत कोणाला दुःख देतात त्यांच्या शरीरामध्ये मी जो आहे आत्मरूपेण त्याचा ते द्वेष करतात प्रद्विषंतः द्वेष करतात त्याचं महत्व त्यांना वाटत नाही दुर्लक्ष करतात त्यामुळे मी आता जे आधी सांगितले की ती बाष्पासारखं तो आत्म दाबला गेलेला असतो तो सारखं सांगत असतो की अरे बाबा रे करतोयस योग्य नाही एतद अयोग्यम एतद न करणीयम सर्वं तद दर्शयति सूचयति किंतु ते तस्य अवहेलनां कुर्वन्ति दुर्लक्ष्यं कुर्वन्ति द्वेष करणारे प्रद्विषंतः कुत्र कुत्र स्वतःच्या शरीरामधला पण आणि इतरांच्या शरीरामधल्या सुद्धा त्याच्याकडे दुर्लक्ष करतात आत्मपरदेहेषु स्थितम माम म्हणजे मम मयद्दत्वत ब्रह्मतत्वम तत् प्रद्विषंतः द्वेष करणारे ते असतात म्हणजे त्याचा दुर्लक्ष करतात तरी अहंकार बल काम क्रोध यांनी ते युक्त झालेले असल्यामुळं त्यामुळं ते अभ्यसूयक सगळ्यांची निंदाच करतात सगळ्यांची निंदा करणारे अभ्यसूयक इत्युक्ते सर्वेषां जनानां कृते ते विपरीतमेव कथन्ति कथयन्ति तरी एतत् सर्वं ते कुर्वन्ति तादृशाः ते जनाः सन्ति तरी तेषां असहमानाः इत्युक्ते तेषां सहमती नास्ति कोऽपि किमपि वदति त्याला ते विरोधच करणार म्हणजे ते दुसऱ्यांची निंदा नालस्ती करणारेच ते लोक आहेत असे त्यांचं वर्णन केलेलं आहे असतो तरी ते किं कुर्वन्ति ते कीदृशाः सन्ति लक्षणानि आत्मसंभाविताः स्तब्धाः धनमानमदान्विताः नामयज्ञैः दम्भेन अविधिपूर्वकं यजन्ते ते कीदृशं तेषां प्रथमम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः तेषां समीपे तत् सर्वमस्ति माम् आत्मपरदेहेषु मां ते प्रद्विषन्तः अभ्यसूयकाः अपि सन्ति इति क्रियापदम् तर्हि तादृशान् जनान् अहं किं करोमि इति भगवान् वदति एतत् सर्वं तेषां गुणवर्णनमस्ति अवगुणवर्णनं तर्हि तादृशं तर्हि तत्र यदि तात्पर्यम् अत्र पश्यामः तत्र किं लिखितमस्ति तर्हि ते हि आत्मानं पूज्यत्वेन प्रचारयन्ति केवलम् आत्मानमेव पूज्यत्वं तेषामस्ति प्रचारयन्ति तादृशम् आचरणं कुर्वन्ति अविनीताः म्हणजे नम्र नसलेले अविनीताः भवन्ति धनमानमदैः उपेताः भवन्ति धनमान मद इति सर्वमस्ति तेन एव ते भवन्ति तादृशाः ते सोमयाजि प्रवृत्तिभिः शब्दैः आत्मनः व्यपदेशम् इच्छन्तः अश्रद्धया अशास्त्रीयक्रमेण च कथंचित् यागं कुर्वन्ति याग पद्धती असते सोमयाजी पद्धती असते त्या पद्धतीने म्हणजे सोमयाग म्हणजे सोमयाज म्हणजे जो योग्य पद्धतीने जो यज्ञ करतो तो सोमयाज त्या पद्धतीने सोमयाजी प्रभृती त्याच्यासारख्या या म्हणजे शास्त्रीय पद्धतीने जे यज्ञ करतात आणि त्याप्रमाणे जे शब्द इत्युक्ते तिथे वेदवाक्यांनी जे करतात ते त्याप्रमाणे करत नाहीत ते स्वतःच्याच मनाने ते करतात तादृशः जनाः
अश्रद्धया कुर्वन्ति अशास्त्रीय क्रमेण च कथंचित यागम कुर्वन्ति तेषु अहंकार बल दर्पादयाः निवासम कुर्वन्ति. त्यांच्यामध्ये हे सगळेच निवासाला आलेले आहेत, अहंकार बल आणि दर्प. एतादृशः ते असूयापराः असूयापराः सर्वेषु शरीरेषु अंतर्यामितया अंतर्वर्तमानं मां खेदयन्ति. मी सगळ्यांच्या शरीरामध्ये अंतर्यामी अस्मि, तत्र वसामि. अंतर्यामिता इत्युक्ते आतमध्ये असणे, आणि तया अंतर्यामितया आतमध्ये याती म्हणजे जाणे, अंतर्यामी म्हणजे जातो. आत गेलेला जो असतो म्हणजे प्रत्येकाच्या, त्या पद्धती, ती व्यवस्था अंतर्यामिता म्हणजे आत जाण्याची प्रक्रिया. तर अंतर्यामितया आत जाण्याच्या प्रक्रियेने मी जिथे वर्तमानम क्षानच रूपम तरी तिथे असलेल्या मला त्रास देतात, म्हणजे माझे दुर्लक्ष करतात. येतात सर्व ते तादृशा संती. त्यांना मी काय करतो? तानहं द्विषत क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु. तान् सर्वान् अहं द्विषतः. ये द्विषतः इत्युक्ते ये द्वेषं कुर्वन्ति. द्विषतः शत्रुरूपमस्ति. तत्र द्विषत् इति प्रातिपदिकं भवति. द्विष इति धातु. द्विष तत्र शत्रुरूपं द्विषत् भवति. ते द्वेष करणारे. द्विषतः क्रूरान् अशुभान् तान्, ते सगळे अशुभ, अपवित्र, न शुभा अशुभः. तादृशः ये नराधमाः, नरेषु अधमाः, तादृशः जनान्. द्विषतः द्वेष करणाऱ्या क्रूर जनांना, अशुभान जनांना, तान नराधमान, ते नराधमाः, नरेषु अधमाः, तान सर्वान संसारेषु आसुरेषु, त्या संसारातल्या आसुरीषु योनिषु, हे सगळ्यांना आसुरी योनीमध्ये एव अहम क्षिपामी, त्या सगळ्यांना मी आसुरी योनीमध्ये फेकतो, क्षिपामी टाकत असतो. अजस्रम इथे पुनः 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 पुनः, अजस्रम इत्युक्ते पुनः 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 पुनः, निरंतरम, सततम सततम, तानेव अहम आसुरीषु योनिषु एव क्षिपामि. अजस्र इति शब्दस्ते किंचित अस्ति, अ अधिक जस इति धातु, जस्यति म्हणजे टू सेट, टू लिबरेट व स्वेट, त्यामध्ये ठेवणे, तिथे नियोजन करणे, या अर्थाने अजस्र. इथे मराठीमध्ये जो अजस्र म्हणजे अगदी प्रचंड वगैरे असा अर्थ आहे, तो अर्थ इथे येत नाही, म्हणून मी सांगितलं. मराठीत आपण अजस्र आहे, किती ते यंत्र केवढं अजस्र आहे, असं आपण तो अजस्र वेगळ्या अर्थाने घेतो. इथे अधिक जस, जस्यती चतुर्थगणस्य धातू असती. इत्युक्ते टू सेट, ठेवणे, तिथे फिक्स करणे. त्यांना मी तिथं फिक्स करत असतो. कुठे फिक्स करत असतो? या आसुरी योनीमध्येच फिक्स करत असतो. तान् सर्वान् क्षिपामि तत्र. ये मां द्विषन्ति क्रूराः अशुभाः च सन्ति आसुरगुणसम्पन्नाः तादृशान् नरापसदान् अहं सर्वदा संसारे एव पातयामि. कीदृशं? तत्रापि आसुरस्वभावेषु एव जन्म कल्पयामि. त्यांना कायम आसुरी योनीतच टाकत असतो. त्यांना उत्कर्षाची संधी मिळतच नाही. ती सुद्धा मिळत नाही असं नाही. प्रल्हादासारखा एखादा जन्माला येतो, हिरण्यकश्यपूच्या पोटात येत असतो जन्माला, परंतु त्यांनी पुढं त्याची सुद्धा हे करू शकतो, म्हणजे नाही असं नाही. परंतु आसुरी योनीतच टाकत राहतो. आणि मग सामान्यतः किं भवति, अपवादरूपेण प्रल्हादस्य अपवादः भवति, किन्तु अन्ये सन्ति. आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम. त्यांची गती शेवट काय, त्यांचं भविष्य काय आहे? शेवटी ते सर्वे अधमां गतिम यान्ति.
अधमाम गतिम यांती, अधमगतीला ते जाऊन पोचतात. की हे कौंतेय, आसुरीम योनिम आपन्नाः अहमेव ताम सर्वान आसुरीम योनिम प्रेषयामि. तरी यत् प्रापन्ना इत्युक्ते प्राप्तः, यैः तत् ता सा आसुरी योनि प्राप्ता तादृशम् आसुरीं योनिम् आपन्नाः ते जनाः मूढाः माम अप्राप्य तेषां कृते मम प्राप्ती तु अशक्या, मला न प्राप्त करून एव ततः जन्मनी जन्मनी, प्रत्येक त्यांना मोक्ष तर विसराच, पण त्यांना पुनर्जन्म आहे तो सुद्धा कुत्र अधमाम गतिम यांती, त्यांचा नाशच होत जातो. म्हणजे त्यांना मोक्षप्राप्ती दूरच राहिली, सत्वगुणाच्या आधिक्येनं त्रिगुणातीत अवस्था होऊन मोक्षप्राप्ती दूरच राहिली. त्यांना आधी आसुरी योनीतच टाकले, म्हणजे तमोगुणाचाच उत्कर्ष परत परत होत राहणार आहे त्यांच्यामध्ये, ते कधीच सुधारणार नाही. आणि ते पुन्हा करता करता माझी प्राप्ती अप्राप्य ते पुन्हा अधमाम गतिमेव गच्छन्ति. तरी क्षम्यतां महोदय, एक शंका पृच्छामि वा? हा, अत्र भगवान् यद् वदति तत् येषां जनाः अहं नरकेषु स्थापयामि, तत्र भिन्नश्रद्धा भवति किल, आतङ्कवाद्यः तेषां धर्मः तु अस्ति, ते स्वर्गं प्राप्यते यदा ते अस्माकं इतरधर्मान् जनान् पीडयन्ति वा मारयति चेत् ते स्वर्गप्राप्तिं लभ्यते. अस्माकं सनातनधर्म यत् कथति तत्र नरकेषु तस्य पतनं भवति. तर्हि अस्य निर्णयः कः? निर्णयस्य कृते एव भगवान् वदति, अग्रे मे अध्याये वदति, अहमेव पुनः पुनः वदन् अस्मि किल, तत्र सत्त्वरजतम इति त्रयः गुणाः सन्ति. तर्हि सत्त्वगुणस्य आधिक्येन एतत् सर्वम् अस्माकं चिन्तनमस्ति. तेषां चिन्तनमपि तेषां मनसा योग्यमेव अस्ति किन्तु तत् तमोगुणस्य आधिक्येन अस्ति. श्रद्धा अपि श्रद्धात्रय विभागयोगः अग्रे आगच्छति. श्रद्धा अपि प्रकारः त्रयः, त्रिविधा भवति. आमां त्रिविधा भवति. श्रद्धा अपि, तप अपि, यज्ञ अपि, तेषामपि सर्वे यज्ञ सर्वे एव तत्र, अतः एव अग्रिमः अध्यायः आगच्छति. परन्तु भवतः यः प्रश्नः अस्ति सः एव प्रश्नः मनसि आगच्छेत्, अतः एव अग्रिमः अध्यायः अस्ति. अस्तु अस्तु अस्तु, अहं प्रतीक्षां करोमि. तस्य उत्तरम् अग्रिमे अध्याये अस्ति. एषः एव प्रश्नः आगच्छति मनसि, अरे तेषामपि श्रद्धा अस्ति किल, किन्तु सा श्रद्धा भिन्ना अस्ति, विपरीता श्रद्धा अस्ति. परन्तु सत्यं तु एकम् एव न, चित्रगुप्त तु एकमेव, ब्रह्मतत्त्व तु एकम् एव. किन्तु तत्तु उपरि अस्ति न, एतत् तत्तु पराप्रकृतिमध्ये अस्ति, अपराप्रकृतिमध्ये चिन्तनं विद्धम्. सर्व तु एकमेव, तत्र सुप्रीं कोर्ट् मध्ये निर्णयः कः भविष्यति? तत्र भविष्यति, निश्चयेन भविष्यति, एते न जानन्ति. एते ते जनाः न जानन्ति. यदि भवान् प्रवीण संजय राउत महोदयमपि पृच्छति, भवान् किमर्थं करोति, तस्य समीपे अपि उत्तराणि सन्ति एव. अरे अहम् एवं तु सर्वम् उत्तमं करोमि, मम कृते सर्वं धनम् आवश्यकम् अस्ति, तस्य चिन्तनं तस्य परे न गच्छति एव. तमोगुणस्य उत्कर्षेण तस्य द्रष्टुमेव न शक्नोति अन्यत् किमपि, तत्र तमोगुणस्य उत्कर्षः. ते जनाः वाल्याकोली एव तिष्ठत्, यदि चिन्तनं तेषां कृते अवसरः दत्तः अस्ति, आत्मस्वातन्त्र्यं दत्तमस्ति, तेषामपि यः क्षेत्रज्ञः अस्ति वारं वारं सूचयति एतद् न योग्यम् अयोग्यं, किन्तु तत्र ते दुर्लक्ष्यं प्रद्विषन्तेभ्यः सूयकः इति इदानीमेव उक्तमस्ति. ते असुरीजनाः किं कुर्वन्ति, ते तत्र दुर्लक्ष्यं कुर्वन्ति. मम किम् अत्र यत् उक्तमस्ति, प्रद्विषन्तो मामात्मपरदेषु प्रद्विषन्तो अभ्यसूयकाः,
एतस्य वर्णम् अत्रैव उत्तरमस्ति। अतः एषा तत्र त्रिगुणात्मका प्रकृतेः सर्वं वर्णनं कृत्वा चतुर्दशे अध्याये सर्वं समाप्तम् अभवत्। किमर्थम् एषः अध्यायः आगतः? तर्हि तत्र आत्मस्वातन्त्र्यम् अस्ति वा न? एतस्य उत्तरं दातुमेव एतदस्ति। आसुरीप्रकृतिजनाः न चिन्तयन्ति। तैः अपि चिन्तनं कृत्वा तेषां वाल्या यः अस्ति तस्यापि वाल्याकोळि भवितुम् अर्हति। वाल्याकोळ्याः वाल्मीकि ऋषि भवितुम् अर्हति। वाल्मीकि ऋषि भवति भवितुम् अर्हति। भवितुमर्हति आम्। परन्तु तस्य ते कृते न इच्छन्ति, ते स्वातन्त्र्यमस्ति। जनाः न इच्छन्ति, न इच्छन्ति, न चिन्तयन्ति एव। न चिन्तयन्ति एव। तेषां कृते मार्गदर्शकः अपि गुरुः अपि न लभ्यते। यदि गुरुः सम्यक् भवति तर्हि सः मार्गदर्शनं कृत्वा तत्रापि तेषामपि उद्धारं कर्तुं शक्नोति। तेषां किन्तु गुरुः अपि गुरु अपि समानेव न। गुरुषु अपि सात्विकी गुरुः, राजसी गुरुः, तामसी गुरुः भवितुमर्हति। तामसी गुरु, आम्। तत्रापि सर्वं गुणत्रयविभागः अस्ति एव। अतः एतः भिन्नप्रकारः कृतः कि अत्र आसुरीप्रकृतिजनाः तथा एते सर्वे तामसी जनाः, राजसी जनाः, ते तेषां कृते आत्मस्वातन्त्र्यम् अस्ति। गणद्वयं कृतमस्ति, असुरी तथा दैवी। किन्तु तत्र वाटर् टैट् कम्पार्ट्मेण्ट् न स्थापितमस्ति। इतः तत्र गन्तुं शक्यते, ततः अपि अत्र गन्तुं शक्यते। तत् केवल अस्माकं सनातनधर्मे एव तत् चिन्तनमस्ति, एतत् चिन्तनम् अस्ति। अन्येषु धर्मेषु नास्ति, एतत् प्रकार तादृशं चिन्तनं चिन्तनमेव नास्ति, नास्ति, तादृशी कल्पना एव नास्ति न। कल्पना एव नास्ति। आम् आम्। तत्र परा प्रकृति अपरा प्रकृति एतत् सर्वं यत् चिन्तनं वेदे उक्तमस्ति, उपनिषत्सु उक्तमस्ति, तादृशं चिन्तनमेव अग्रे अन्ते नास्ति। ते किञ्चित् किं वदन्ति, प्रकृतेः ख्रिस्तीधर्मजनाः किं वदन्ति, सृष्टेः निर्माणं कथम् अभवत्? तेषां किमस्ति, अदाम आणि ईव या दोघांच्या संबंधातूनच सृष्टीचं निर्माण झालं, हे त्यांचं चिंतन आहे। त्यामुळे ते इथे जे सांगितलं त्यांनी अपरस्पर संभूतम किम अन्यत् कार्य हेतु हे तादृशं चिन्तनमेव तत्र भिन्नमस्ति। अस्माकं चिन्तनमेव विशालमस्ति। बहु विशालविषयमस्ति, बहु बृहत् चिन्तनमस्ति एतत्। अस्ति एव, अस्माकं सौभाग्यमस्ति। अहं भाग्यम्, अहोभाग्यम्। यस् यस्, अहं भाग्यवान् अस्मि कि ईदृशी जनेषु ईदृशी किं ईदृशी व्यवस्थायाम्, ईदृश्यां व्यवस्थायाम् अस्माकं जन्म अभवत् इति अस्माकम् अहोभाग्यम्। अस्माकं भाग्य एव अस्ति भवतः दुर्लभं भारते जन्म इति वदन्ति किल। अस्माकमपि अभाग्यमस्ति, भवान् तुल्यतम भाष्यकारः अस्माकं लभमानः अस्ति। धन्यवादः महोदय, धन्यवादः। मम चिन्तनं किमस्ति, 2025 मध्ये मम चिन्तनमस्ति। परन्तु एतत् सम्यक् अस्ति महोदय, चिरन्तन सत्यमेव। तत्र ये चिन्तनम् अस्ति अस्माकं तत् एव सत्यं, प्राक्टिकल्, तस्य अप्लैड्। आम् आम्। तर्हि अग्रे गच्छामः महोदय। पुरुषोत्तम दादा म्हटले तसं भारतात जन्म मिळाला हे ग्रेट आहे, भगवद्गीता ग्रेट आहे, आणि तुमच्याकडनं ती उत्तमरित्या समजून घ्यायला मिळते हे अजून ग्रेट आहे। म्हणजे आम्ही भाग्यवान आहोत। मम भाग्यमस्ति सर्वात जास्त आम्ही भाग्यवान। भगवान मम कृते एतत् सर्वं चिन्तनं भगवता दत्तमस्ति, एतत् मम अभाग्यम्। तर्हि अग्रे पश्यामः। आसुरीं योनिमापन्ना मूढा जन्मनि पुनः किं भवति, एतत् सर्वम् अहं तान् प्रेषयामि। तर्हि ते अधमां गतिं गच्छन्ति। आसुरीं योनिमापन्नाः मूढाः जन्मनि जन्मनि पुनः पुनः माम् अप्राप्य, मम प्राप्ति न भवति, अतः अधमां गतिं
यान्ति अग्रे तर्हि अर्जुन तादृशानाम् असुरस्वभावं प्राप्तवतां नराधमानां न कदापि मम प्राप्तिः भवति ते हि प्रत्येकस्मिन् जन्मनि क्रमेण नीचाम् एव गतिं प्राप्नुवन्ति एकैकं पदम् अध अध एव गच्छन्ति तत् किमर्थं भवति तत् एतत् सर्वं भवति तस्य कृते उपायः अस्ति वा न तैः अपि वाल्मीकिं भवितुं शक्यते वा न तदा भगवान् वदति यस् सर्वेषां कृते अवसरः तु अस्ति एव कथं करणीयं तैः अपि किं करणीयं तेषामपि उद्धारार्थं भगवान् तु अहिल्यायाः अपि उद्धारं कृतवान् सर्वेषाम् उद्धारं तु करोति एव तर्हि तेषामपि उद्धारं करोमि किन्तु तदर्थं किम् आवश्यकम् इति भगवान् अग्रे वदति एकविंशतितमे श्लोके अग्रे भगवान् एतत् सर्वं वर्णनं कृत्वा असुरीं जनानां वर्णनं कृत्वा तेषां कृते अपि तर्हि किमपि तु परिष्करणं कृत्वा अग्रे उपरि आगन्तुम् अवसरः अपि अस्ति तेषां कृते तैः किं करणीयं तर्हि भगवान् अग्रे वदति त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतत्त्रयं द्वारमस्ति तर्हि त्रिविधं द्वारमस्ति तीन प्रकारचं दार आहेत कोणाची दार आहेत ही नरकस्य द्वारमस्ति आत्मनः नाशनं नरकस्य इदं त्रिविधं द्वारम् अस्ति किं किं कामः क्रोधः तथा लोभः तस्मात् एतत्त्रयं त्यजेत् कामः क्रोधः तथा लोभः याच्यावरती जर आपण नियंत्रण केलं तर सगळं शक्य आहे ही नरकाची तीन दारं आहेत नरकस्य द्वारत्रयम् अस्ति किमस्ति प्रथमं तु कामः अस्ति इच्छा तस्य कंट्रोल आवश्यकं मम कृते एतद् आवश्यकं मग तिथे ती इच्छा सुरू झाली की मग त्याच्यासाठी वाटेल ते सुरू होतं म्हणजे प्रथम ध्यायतो विषयान् पुसा संगत्तेषु उपजायते संगात संजायते कामः प्रथमं तू त्याच विषयाचं सतत ध्यान करत राहिलं मग तोच विषय म्हणजे चांगलं ऐकणं आता त्याला उत्तम उदाहरण मद्याचं घेऊया आपण मद्यम त्या मद्याचं चिंतन मग मला कधी मिळेल मद्य प्यायला कधी सुरुवात होईल त्याचं चिंतन मग आज रात्री पार्टी करूया किंवा पुढच्या उद्या पार्टी करूया रात्री बघ उद्या नको आजच करूया आज कशाला थोडं आधी संध्याकाळीच करूया संध्याकाळी कशाला आत्ताच करूया हे सगळं जे ध्यानम सुरू होतं त्यांनी संघ तयार होतो मद्याच्या बोधी संघ आणि संघात संजायते काम मग काम सुरू होतं इच्छा सुरू होते पण ती काय सफळ होत नाही सगळे लगेच काय बसायला तयार होत नाहीत बाकीचे कोणी मिळत नाही पैसेही नसतात धनही नाही काही नाही सगळं गेलेलंच असतं मग काय होतं तीव्र इच्छा ते मिळत नाही मग काय होतं क्रोध कामात क्रोध क्रोधात लोभ हे संघात संजायते काम कामात क्रोधो विजायते क्रोधात भवती सम्मोह आता क्रोध झाला की सगळं बुद्धी योग्य अयोग्य निर्णय करण्याची शक्तीच नाहीशी होते क्रोधात भवती सम्मोह आणि सम्मोहात स्मृतिविभ्रम स्मृतिभ्रंशात बुद्धिनाशो बुद्धिनाशात प्रणश्यती तर ते पीत पीत लोळतच राहतात सगळं वाटोळं होतं सगळं समाजाचं स्वतःच्या घराचं सगळ्याचं वाटोळं होत राहतं कारण मूळ ती इच्छा तयार केली मग तिथेच जर कंट्रोल केला इच्छाच नको मद्य नकोच मला हे जर आपण त्यांनी पहिल्यांदाच विचार केला किंवा आता अगदी त्याचं सुद्धा दारूचे व्यसन असलेल्यांना सुद्धा व्यसनमुक्ती केंद्रामध्ये हेच शिकवलं जातं गीतेचं अध्ययन सुद्धा त्यांना शिकवलं जातं की अरे हा विचार कर तुझ्या मनातला जो तुझ्या ह्याच्यातला भाव आहे तो महत्वपूर्ण आहे तो देव आहे त्याचा तू अवमान करतोयस हे सारखं चिंतन करत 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 त्या चिंतनातून त्यांचा काम नष्ट केला जातो पहिल्यांदा काम म्हणजे इच्छा काम गेला की क्रोध गेलाच लोभही गेलाच सगळंच जातं त्यामुळे व्यसनमुक्ती केंद्रामध्ये याच पद्धतीने शिक्षण गीतेचं शिक्षण सुद्धा दिलं जातं त्याचा चांगला उपयोग होतो इंटरव्हेन्शन चांगलं होतं ते ही त्रिविध नरकाची जी दारं आहेत काम क्रोध तथा लोभ इदम
आत्मनः नाशनम नरकस्य त्रिविधम द्वारम तस्मात एतत्त्रयम त्यजेत. यांचा त्याग केलाच पाहिजे. कामापासून मुक्ती झाली पाहिजे, कंट्रोल असलं पाहिजे. म्हणजे उपभोग घेऊच नका असं नाही कोणी म्हणत आहे. म्हणजे आम्रफलम चांगलं मिळालंय तर खायचा आनंदच सोडा असं म्हणत नाही कोणी, परंतु त्याच्यासाठी आसक्ती नसावी. मला नाही मिळालं तर मला मिळालंच पाहिजे, मग तो काम तिथे. त्यामुळे ऍडिक्शन गोष्टी ज्या आहेत त्या टाळल्या पाहिजेत. आम्रफलम नाही मिळालं तरी काय फार बिघडत नाही, पण मद्याची एकदा सवय लागली तर ती मद्य मात्र ते ऍडिक्शन सुरू होतं. हॅबिच्युएशन आणि ऍडिक्शन असे दोन शब्द त्याच्यामध्ये आहेत. हॅबिच्युएशन म्हणजे सवय, ती सोडता येते. सवय म्हणजे चहा पान आहे, प्रतिदिनम चहा प्यायची सवय, पण तुम्ही जर अगदी मनापासून ठरवलं तर ते एका मिनिटात सोडता येऊ शकतं. त्याला हॅबिच्युएशन म्हणतात. हॅबिट आहे, सवय आहे, ती सोडता येते. आणि ऍडिक्शन इथे भिन्न हा विषय. ऍडिक्शन तुम्हाला पूर्ण ठासून तुमचा गुलामच करून टाकतं ऍडिक्शन. त्यातून तुम्हाला मुक्तता होत नाही, त्यात तो सोडत नाही. मग त्याच्यामध्ये हे सगळे आले, इतर जे नुसतं मद्य नाही, मॉर्फिन प्रॉडक्ट सगळे. त्यामुळे त्यांचे चांगले उपाय आहेत, वेदनाशामक म्हणून त्यांचा उपयोग पण आहे. मॉर्फिन आम्ही प्रचंड प्रमाणात वापरलेलं आहे अनेस्थेसियामध्ये, पण त्यात तेवढ्या पुरतं, त्या कारणापुरतं. म्हणजे ते सांगितलं की जगात कुठलीही वस्तू अशी नाही, असं सुभाषित आहे ना, की ज्याला गुण नाही. फक्त योजका तत्र दुर्लभा. त्याचा योग कुठे? इव्हन अल्कोहोल मध्ये सुद्धा काही चांगले गुण आहेत. अल्कोहोल ते किती? 1 चमचा. त्याच्यात अल्कोहोलमध्ये जंतुनाशक सर्व आहे, स्टिम्युलस आहे, पण तो अत्यंत कमी मात्रेमध्ये आहे. त्याची सांगितलं ना, कुठलीच गोष्ट, कुठलीच दुर्जन वस्तू नाही की ज्याच्यामध्ये कुठलाही गुण नाही, असं सुभाषित आहे. योजका तत्र दुर्लभा. त्याचा उपयोग योग्य प्रकाराने केला पाहिजे. म्हणजे त्रिगुणात्मक आपण जे म्हणतो त्याच्यात सुद्धा तमोगुणाचा सुद्धा उपयोग आहे. तमोगुणचं अगदीच वर्जन असावं. तमोगुण नसेलच तर तुम्हाला झोपच येणार नाही, निद्रानाश. रजोगुण असल्याचं आयुर्वेदिक हायपर औषधावर दिलेलं असतं ना, सेल्फ जनरेटेड अल्कोहोल 9%. हा असतात ना, शरीरामध्ये सुद्धा तयार होतच, प्रत्येक वस्तूमध्ये असतं. तरी हे सगळं जे आहे औषधांमध्ये आपण दिलेले आहेत ना सगळ्या, पण 10% किती असतं ते औषधामध्ये. लोक हे दाखवणारे, ज्यांना पिणे वाले को पिणे का बहाना चाहिए, ते लोक दाखवतात अहो तुमच्या औषधात अल्कोहोल आहे. पण औषधात अल्कोहोल म्हणजे किती दाखवलंय तुम्ही? जे कफ सायरप किंवा कुठल्याही औषधामध्ये 10% असते. 10% म्हणजे किती? बियर असते, बियर 10% असते, 8 to 10%. विस्की 40%, 50% अल्कोहोल असतं, बाकीचं पाणी. पण हे जे 8% आहे ते किती? औषध किती घेतो तुम्ही? बाटली नाही घेत, अर्धा चमचा, 1 चमचा, 2 चमचे, म्हणजे किती प्रमाणात आलं ते? अत्यंत अल्प प्रमाणात आहे, तेव्हा त्याचा तिथे उपयोग आहे. त्याची मात्रा महत्वाची आहे. तसं मॉर्फिन आणि त्याचे प्रॉडक्ट्स, मॉर्फिन, पेथिडीन, बरेच सगळे हिप्नॉटिक अनॅल्जेसिक्स म्हणून एक मोठा विषय आहे. ते सगळे ड्रग्ज आहेत, त्यांचा उपयोग केला जातो. त्याच्यामुळे वेदनाशामक आहे, भरपूर वेदना जातात, अनॅल्जेसिक्स आहेत ते सगळे. पण त्याचं प्रमाण किती आणि कुठे? ऍडिक्शन लेवलला जाणार नाही या पद्धतीनेच ते वापरावं लागतं. पेथिडीन, मॉर्फिन, फेंटामिन त्यातल्या त्यात एक चांगले ड्रग, एक गोष्ट कमी करून चांगले आणले. तर फेंटामिनचा यूज मी सुद्धा भरपूर केलेला आहे पेशंटसाठी, अजूनही करतात. फेंटामिन देतात चांगल्यापैकी भरपूर, पण ते किती आणि त्याच्यानंतर नाही, म्हणजे ऍडिक्शन होईपर्यंत नाही. आणि मग कित्येक डॉक्टरांना सुद्धा त्याचं ऍडिक्शन झालेलं आहे. आहेत उदाहरणं, घेऊन स्वतः. मग मॉर्फिननी, माझ्यासमोर काही उदाहरणं आहेत की त्यांना तशी ऍडिक्शन झालेले आहेत. आणि वाट लागली आहे त्यांची, कारण मग पुन्हा काम, तो नाही मिळाला तर क्रोध, मग विचार सगळा नष्ट होऊन, आपण एवढे डॉक्टर, एवढं सगळं छान विचार, तो सगळा नष्ट होऊन, सारासार विचारच नष्ट होऊन, जे काही मला पाहिजे म्हणजे पाहिजे, या कामात क्रोधात भवती समूहा, क्रोधात भवती स्मृतिविभ्रमा, स्मृतिभ्रंशात बुद्धिनाशो, किती काय बुद्धी सगळं बुद्धिनाशात प्रणश्यती, असे नाश झालेला आहे बऱ्याच जणांना. त्यामुळे हे नरकाचे 3 दार आहेत, त्याच्यावर कंट्रोल असला की सगळं छान होणार आहे. नाशनम काम क्रोध तथा लोभ एतत् त्रयम त्यजेत तेन एव सर्वं सम्यक भवती.
एषः मार्गः दत्तः अस्ति भगवता। तर्हि यद्यपि इदानीम् अस्ति तथापि उत्थापनार्थं तत् सर्वं शक्यमस्ति। काम त्यजतु। अस्तु। अग्रे भगवान् स्वयं वदति, एतैर्विमुक्त कौन्तेय तमोद्वारैः श्रीभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम्। एतैः विमुक्तः, एतैः इत्युक्ते काम काम क्रोध तथा लोभ, एतैः ये विमुक्तः, हे कौन्तेय, तमोद्वारैः, त्रिभिः त्रिभिः तमोद्वारैः, एतैः त्रिभिः तमोद्वारैः ये विमुक्ताः नरः, यः विमुक्तः नरः आत्मनः श्रेयः आचरति, स्वस्य कृते यत् योग्यं तदेव तस्यैव आचरणं करोति, तेन ततः परां गतिं याति। परां गतिम् इत्युक्ते मोक्षप्राप्तिं प्रति गन्तुं शक्नोति। तर्हि हे कौन्तेय, अर्जुन, नरकद्वारैः एतैः कामादिभिः त्रिभिः विवर्जितः मानवः स्वस्य हितं यदि करोति तर्हि सः अत्यंत प्रशंसनीयम् उत्कृष्टं मोक्षम् अधिगच्छति। तेषां कृते एषः मार्गः, ये आसुरी संजय राउत महोदयस्य कृते अपि एषः मार्गः अस्ति। सः यदि एतत् नरकस्य द्वारत्रयं त्यजोति तर्हि तस्य कृते अपि परमां गति भवितुम् अर्हति। ज्ञानेन सर्वं पापं कर्मणा भस्मसात् कुरुते। यदि भगवता ज्ञानं तस्य कृते अपि भवति तर्हि तेन यदि वयं सः अनन्तरं कार्यं करोति तर्हि तस्य कृते अपि मोक्षः दत्तः अस्ति। किमपि तु यत् पूर्वकृतं कर्म अस्ति तस्य डिपॉजिट अस्ति, लोन अस्ति, लोन तस्य किं परिपूर्णतां कृत्वा अनन्तरं तस्य कृते अपि मोक्षप्राप्तिः भवितुम् अर्हति। किन्तु कुत्रचित् तु प्रारम्भः करणीयः। किन्तु अग्रे यत् तादृशं न करोति तस्य कृते अपि किं करणीयं, किं योग्यं, किं करणीयं, तदर्थं किं प्रमाणं, किं योग्यम्। इदानीं यथा महोदयः प्रश्नं कृतवान्, तेषां मनसि अपि एतत् सर्वमस्ति, 32 हुरे स्वर्गप्राप्तिः, किन्तु तस्य कृते किम् अस्ति, प्रमाणमस्ति वा किमपि? प्रमाणं तेषां धर्मेण दत्तं प्रमाणं न, योग्यं प्रमाणं किम्? अतः शास्त्रम् आवश्यकम्। शास्त्रं तत्र प्रमाणमस्ति। रामचन्द्रमहोदयः वदति अतः न, किं शास्त्रं किं वदति। तर्हि ज्येष्ठः श्रेष्ठः ऋषयः किम् उक्तवन्तः, तत् शास्त्रं महत्त्वपूर्णमस्ति। अतः अन्यथा मार्गदर्शनार्थं किं योग्यं मार्ग, गुरुः योग्यः आवश्यकः इति वदामः। गुरुः यदि तामसी अस्ति, मद्यं पिबतु भवन्तः सर्वे तादृशं यदि सः गुरुः एव मार्गदर्शनं करोति स्वयं पीत्वा, तद् कथं? तर्हि तदर्थम् अग्रिमः श्लोकः अस्ति, यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। तर्हि शास्त्रप्रमाणम् आवश्यकमस्ति। प्रमाणं किं? योग्यम् अयोग्यं केन वक्तव्यं? तर्हि यद् योग्यमस्ति शास्त्रविधिम् अनुसृज्य, शास्त्रपद्धतिम् उत्सृज्य, उत्सृज्य इत्युक्ते परित्यज्य, शास्त्रं यद्यत् किम् उक्तमस्ति तद् न दृष्ट्वा वा ज्ञात्वापि तत् परित्यज्य, यः कोऽपि शिक्षकः गुरुः जानाति मद्यं न योग्यं सर्वं, किमर्थं? तर्हि तत्र पुस्तके अपि उक्तमस्ति सर्वं, मद्यम् अयोग्यमेव, मद्यस्य दुष्परिणामः सर्व कुत्र कुत्र लिवर् उपरि भवति, सर्वत्र भवति। मद्यस्य अतिसेवनेन तत्र बहवः दोषाः भवन्ति शरीरे, लिवर् तु गच्छति एव। तथा धूम्रपानेन अपि तत्र बहवः दोषाः सन्ति, खासः भवति, फुफ्फुसस्य हानिः एव भवति पूर्णतया। एतत् सर्वं ज्ञात्वा अपि विसृज्य, किमर्थं ज्ञात्वा? पुस्तके लिखितमस्ति, ग्रन्थे लिखितमस्ति सर्वं। तर्हि मेडिकल् पुस्तके सर्वं लिखितमस्ति, दोषाः के, स्मोकिंग,
स्मोकिंग हॅजार्ड्स् अस्माकम् एनेस्थेसिया मध्ये अपि स्मोकिंग हॅजार्ड यः स्मोकिंग करोति तस्य कृते रिस्क वर्धते तस्य कृते एनेस्थेसिया शस्त्रक्रियायाः या किं हानि चान्सेस् हानि वर्धते कथं वर्धते तर्हि तस्य कृते अपि सर्वं दत्तमस्ति पुस्तके सर्वं लिखितमस्ति शास्त्रैः सिद्धमस्ति तथापि यः शास्त्रविधीम् उत्सृज्य ते फाट्यावर मारा काय असं म्हणून तो शिक्षक तोच गुरु जर सांगत असेल पोरांना नाही नाही रे पोरांनो काही नाही घ्या ओढा मी ओढतो आपण ओढू करू मजा आणि प्या संध्याकाळी करू पार्टी असतात बरेचसे आहेत कमी नाहीत भरपूर आहेत या पद्धतीने ते जे शास्त्रविधी उत्सृज्य म्हणजे शास्त्रविधी सांगितले माहिती पण आहे पण अतिक्रम्य परित्यज्य कामकारतः स्वच्छंदाचरेण केवलं मम कृते यः काम इदानीम् आवश्यकता अस्ति तर्हि कामपूर्तिमेव कुर्वन्ति कामकारः कामेन कारः कामकारः तेन कामकारेण तर्हि अत्र तस्य प्रत्यय कामकारतः हे काम केवलं कृत्वा तेन आचरणेन ये वर्तन्ते वा यः वर्तते सः मानवः सिद्धिं न अवाप्नोति तस्य कृते कार्यसिद्धि कदापि न भवति सः सुखमपि न लभते सः परां गतिं तु विस्मरन्तु न प्राप्नोति तर्हि यः शास्त्रविधिम् उत्सृज्य कामकारतः वर्तते कामकारतः कामेन कारः इति कामकारः तेन कामकारेण तः इति तसी प्रत्ययः तत्र अस्ति कामकारतः अव्ययं भवति तसी प्रत्ययेन तेन अव्ययं कर्तुं तसी प्रत्ययः अस्ति म्हणजे कामकारेण म्हणजे स्वच्छंदाचरणेन यः वर्तते तर्हि यः शास्त्रविधिम् उत्सृज्य कामकारतः वर्तते सः सिद्धिं न अवाप्नोति न सुखम न पराम गतिम त्याला सिद्धी नाही त्याला सुख नाही त्याला परागती नाही यः खलु पुरुषः खलु म्हणजे तर दुष्ट पुरुषः यः खलु पुरुषः शास्त्रसम्मतं मार्गं विहाय स्वेच्छया संततम अमार्गेण एव संचरति तस्य कार्यसिद्धिः न भवति न सुखम न अपि मोक्षः सः अत्रैव संसारे चिरं पीडाम अनुभवति त्याला याच संसारात परत परत जन्म मृत्यू चालूच आणि तेही नरकात चांगल्या ठिकाणी नाही हा त्याचा मार्ग आहे म्हणून तू काय कर अर्जुना शेवटी उपदेश भगवान शेवटी किम असती हे सगळं सांगितलं रे भाऊ पण शेवटी गुरुनी काय सांगितलं पाहिजे प्रत्यक्ष काय कर मार्गदर्शन केलं पाहिजे ना सांगितलं हे चांगलं आहे ते चांगलं आहे नुसतं डिस्कशन केलं भरपूर प्रचंड परंतु प्रत्यक्ष काय करू ते सांगितलं का नाही ते महत्वाचं आहे ना ते सांगितलं इथे तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम इहार्हसि म्हणून तस्मात् शास्त्रं प्रमाणम शास्त्राला प्रमाण मान कोणी सांगितलं म्हणून शास्त्र काय सांगतंय ते पहा सायन्स की वदती कोणी म्हणतील उद्या एखादा टीचर सांगतोय अरे अल्कोहोलमध्ये काय काय वाईट नाही या चांगली मजा करा मजा येते सगळे डॉक्टर्स आजही मला अत्यंत वाईट पद्धतीने सांगावंसं वाटतं वाईट वाटतं सांगताना की सगळ्या मेडिकल कॉन्फरन्सेस असतात CME प्रत्येक नॉलेज अपडेट ठेवण्यासाठी कंटिन्युअस मेडिकल एज्युकेशन असतं कॉन्फरन्सेस असतात तिथे तुम्ही ज्ञान अपडेट ठेवलं पाहिजे पण तिथे रात्री एक कार्यक्रम असतो ती असते बँक्वेट आणि तिथे भरपूर दारू पितात बरेच जण मला कधीच न पटलेली गोष्ट किती आरामात पितात हा ठीक आहे आमचा कंट्रोल आहे म्हणतात ठीक आहे कंट्रोल असतो पण कधी कंट्रोल सुटेल हे सांगता येत नाही त्या वाट्यालाच कशाला जायचं ठीक आहे त्याने हानी नाही झाली परंतु फायदा तर नक्कीच होत नाही पण ते नाही पटत आणि त्याच्यातून
आज आनंद घेत घेत ते वाढत जाऊ शकतं. त्या वाट्यालाच कशाला जायचं, अग्नीला हात लावायला जायचंच कशाला, पोळणारच आहे हात. पण ते पटत नाही. आजही अनेक ठिकाणी या कॉन्फरन्सेस चालतात, तिथे बँक्वेट असतंच आणि तिथे मद्यपान असतंच. आणि बरेच असे अनेस्थेटिस्ट त्याच्यामध्ये व्यसनी पण झालेले पाहिलेले आहेत, त्यांची वाट लागलेली आहे. हे सगळं बघितलंय स्वतः. तर हे अहं वदामि वा हा अ, अ, अहं मदुरै वारं वारं गच्छामि मम हा ज्ञानं वर्धनार्थं हा तत्र साऊथ इंडियामध्ये मद्यम नॉट अलाउड इन हा कॉन्फरन्स. तद् महत्वपूर्णम् इदानीं तत्र परिवर्तनं भवति. तेव्हा पण ही 10-15 वर्षाची, आता तर मी जात पण नाहीये, पण ही 10-15 वर्षाची तर मला फार आवडलं होतं ते. करेक्ट. आणि त्याच्यासाठी आपण जास्त पैसे भरतो रजिस्ट्रेशनला त्यांच्या मद्यासाठी. करेक्ट. कारण ते खर्च असणारच ना त्याच्यामध्ये. हो ना, म्हणून तर ते आपल्या सगळीकडे करायला पाहिजे. साऊथ इंडियात त्यावेळेस तर नव्हतं, आता माहित नाही. नाही, मम यदा अहं विभागप्रमुखः आसम् तत्र, तर्हि मम विभागे एषः नियमः आसीत्. तत्र पार्टी भविष्यति, विशेषभोजनं मेलनं सर्वं भविष्यति, उत्तममेव. तत्र आनन्दम् अनुभवामः, किन्तु तत्र मद्यस्य म अपि न भवेत्. कदापि न भवति स्म. त्या लोकांनी मला शिव्याही घातल्या असतील, पण घालू देत. कधी मतं भोजनमपि सात्विकं भवेत्. हा तत्सपि सम्यक्. एतत् सर्वं न भोजनार्थं मम किमपि नासीत्, ठीक आहे, पण मद्यं तु न, मद्यं धूम्रपानं कदापि न भवेत् कुत्रापि इति तादृशं मम नियमः आसीत्, किन्तु सर्वेषां नियमः तादृशं नासीत्. अस्तु, तर्हि एतत् सर्वं किम् अस्ति, अत्र भगवता उक्तमस्ति, मया न उक्तमस्ति. तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि. किमर्थं, तर्हि तत्रापि जनाः वदन्ति स्म, अरे रामचन्द्रमहोदय वदति केवलं मूढाः एव, सः न जानाति. तर्हि रामचन्द्रमहोदयस्य कथनं किमस्ति, रामचन्द्रमहोदयः कः, तस्य किमपि नास्ति, शास्त्रं किं वदति इति महत्त्वपूर्णमस्ति, तद् द्रष्टव्यं. शास्त्रं यदा वदति तत्र एतत् सर्वम्, एतत् मॉर्फिन् वा एतत् सर्वं अल्कोहोल् वा सर्वं किं करति, शास्त्रं वदति, पुस्तकानि वदन्ति, रामचन्द्रमहोदयः न वदति. ते अडिक्षन् प्रोन् सन्ति, अडिक्षन् भवति तेन, पुनः तेन अडिक्षन् भवति, पुनः अनन्तरं किं किं भवति, कुत्र कुत्र परिणामः भवति, सर्वं शास्त्रमेव वदति किल, अहं न वदामि. तर्हि शास्त्रं प्रमाणं भगवान स्वयं वदति, मी म्हणतो म्हणून ऐकू नकोस. श्रीकृष्ण स्वतः सांगतात, मी म्हणतो म्हणून नाही, शास्त्र प्रमाणम. तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ. कार्यं किम अकार्यं किम कार्याकार्य व्यवस्थित. कार्यं च अकार्यं च कार्याकार्ये द्वन्द्वसमासः. कार्याकार्ययोः व्यवस्थितिः इत्युक्ते तस्याम् इति षष्ठी तत्पुरुष इत्युक्ते कार्यं किम, योग्यं किम, अयोग्यं किम इति विषये व्यवस्था, इति विषये चिन्तनं, तत् कृत्वा कार्याकार्य व्यवस्थितौ तादृशी तस्मिन् विषये शास्त्रं किं वदामि, शास्त्रम् इति प्रमाणं, तत् ज्ञात्वा, शास्त्रं ज्ञात्वा भवान् किं करोतु, शास्त्रं ज्ञात्वा तस्मात् कार्याकार्य व्यवस्थितौ तुभ्यं शास्त्रं प्रमाणं, तुभ्यं नास्ति तत्र, ते इत्युक्ते भवतः कृते शास्त्रं प्रमाणं, शास्त्रविधानोक्तं कर्म ज्ञात्वा इह कर्तुम् अर्हसि. या जगात कसं वागशील, इह अत्र कीदृश भवतः वर्तनं भवेत्, कीदृशं कर्म कर्तुम् अर्हः भवान्, तर्हि तत्र शास्त्रं यत् वदति, शास्त्रं प्रमाणं स्वीकृत्य, शास्त्र प्रमाणं स्वीकृत्य, श्रीकृष्णः वदति, स्वयं भगवान् वदति एतत्, अहं वदामि अतः न इति भगवता कथनम् एतादृशं, तर्हि अस्माकं कीदृशं भवेत्, शास्त्रप्रमाणं किम् अस्ति. तर्हि शास्त्रं यैः निर्मितमस्ति तस्य प्रमाणम् आवश्यकम्. एतत् शास्त्रे योग्यम् उक्तमस्ति. अतः एषः अपि प्रश्नः आसीत् किल,
कि तत्र सः वदति एतद् उत्तममस्ति, भवान् वदति किमर्थम् एतद् न योग्यम् अयोग्यम् इति भवान् किमर्थं वदति, अरे भवान् कः? हा, तर्हि अहं कोऽपि न, तत्र शास्त्रम् इतः वैद्यकीयक्षेत्रे अपि यः कोऽपि वदति एषः औषधः एतद् औषधम् उत्तमं गुणकारकं, तर्हि कोऽपि अन्यः तत्र न वदति, एषः वदति अतः। तेन किं करणीयमस्ति? क्लिनिकल् ट्रायल्स् करणीयाः, क्लिनिकल् ट्रायल् रिसल्ट्स् पब्लिश् करणीयाः, यदि प्रकाशिता भवन्ति तत्र सर्वं चिन्तनं विचिन्तनं सर्वं भवति, अनन्तरं तत् यदि प्रकाशिता भवति तत् प्रमाणं भवति, तत् प्रमाणं दत्वा पुनः अग्रे गन्तव्यमस्ति। अतः ईदृशी पद्धतिः अस्माकम् अस्ति, एतत् नूतना पद्धतिः नास्ति, ईदृशी पद्धतिः पुरापि आसीत्। अतः भगवान् अपि 4थे अध्याये कथं प्रारंभं करोति, मी तुला सांगतोय हे सगळं कर्मबद्दल सांगितलं, ते 4थ्या अध्यायाची सुरुवात कशी करतात भगवान, की अरे हा योग मी आत्ता तुला काहीतरी सांगतोय असं नाही, हा पूर्वी पण पूर्वापार पहिल्यांदा माझ्या या स्टडीज झाल्या होत्या, त्यावेळेला मी या स्टडी प्रमाणे विवस्वताला सांगितलं होतं, मग त्याच्यानंतर त्याला सांगितलं, मग विवस्वताने मनु इश्वाकवे येतात सर्व, म्हणजे ही परंपरा आहे, हे आमचे पेपर्स पूर्वी पब्लिश झालेले आहेत चांगल्या स्टँडर्ड जर्नल्स मध्ये, त्याचा रेफरन्स देऊन मी सांगतोय तुला, मी काय स्वतः आत्ता तुला वेगळं आत्ता तुला वाटलं की युद्धासाठी तयार करायचंय म्हणून काहीतरी रचून सांगत नाहीये, हे पूर्वापार चाललेलं नॉलेज, रेफरन्सेस, शास्त्रीय पद्धतीत आपण ज्यावेळेला पेपर पब्लिश करतो त्यावेळेला हे सगळं द्यावं लागतं, रेफरन्सेस द्यावे लागतात, प्रत्येक गोष्टीला वरती डोक्यावरती क्रमांक लिहावा लागतो, हे मी म्हणतोय त्याला प्रमाण काय, खाली ते रेफरन्सेस लिहावे लागतात, की ह्या असा स्टडी त्याचा असं झालं, ते शास्त्र प्रमाण, तरी पुरावा प्रमाणम् इत्युक्ते त्याला एतत् रेफरन्सेस आवश्यकमस्ति, तर्हि तादृशं चिन्तनं कृत्वा येन शास्त्रेण यदुक्तमस्ति, केवलम् एतेन उक्तमिति न, तादृशं चिन्त्य किं योग्यं किम् अयोग्यम् एतस्य निर्णयः कथं करणीयः, यथा तत्रैव पश्यं प्रश्नः, कि ते अपि मततायिनः अपि हत्यां कुर्वन्ति, तद् योग्यं तेषां मनसा एतद् योग्यमेव अस्ति तेषां बुद्ध्या एतद् योग्यमेव, तर्हि अयोग्यम् अयोग्यं केन वक्तव्यं, कथं वक्तव्यं, तदर्थं शास्त्रं किं वदति, शास्त्रे किम् उक्तमस्ति इति महत्त्वपूर्णं। तर्हि तेन उदाहरणार्थं शस्त्रक्रिया, तत्रापि कर्तनं करोति, तर्हि हानिः करोति एव, तस्य रक्तस्य हानि, शस्त्रक्रियां यः करोति तत्र तदपि किमस्ति, कर्तयति रक्तस्य हानिः अपि भवति तत्र, तर्हि एतत् योग्यं वा अयोग्यं, किं योग्यं किम् अयोग्यं, तर्हि सः अपि छुरिकायाः उपयोगं करोति, शस्त्रक्रिया शल्यक्रिया तज्ञः, चोरः अपि करोति, किं योग्यं किम् अयोग्यं, केन वक्तव्यं, तत्र शास्त्रं प्रमाणम्, एषः किमर्थं करोति, एतस्य पीडा गच्छेत् अतः एषः करोति, एषः किमर्थं करोति, पीडाः गच्छेत् अतः करोति, अत्र भेदः तादृशः अस्ति, तत्र बुद्धिः महत्त्वपूर्णा अस्ति एव, कर्मणः पृष्ठतः एतत्तु सर्वमस्ति महत्त्वपूर्णं, किन्तु बुद्धिः अपि किं वदति, बुद्धिः योग्या वा अयोग्या, तदर्थं किम् आवश्यकं, शास्त्रं प्रमाणम्, अतः एतत् शास्त्रम् उत्सृज्य शास्त्रानुगुणम् एतत् करोतु, अतः अत्र षोडशोऽध्यायस्य समाप्तिः अत्र स्थगयामः। तर्हि सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। महोदय, हा, मी ज्ञानयोग म्हणजे काय आणि कर्मयोग म्हणजे काय असंच उत्तर तुम्हाला पर्सनलवर पाठवलं होतं, चुकलंय का काही ते? नाही योग्यमस्ति, योग्यं, मला वाटलं तुम्ही काय उत्तर दिलं नाही, नाही चुकलं, योग्यं खाल्ली माती। योग्यमेव, तदैव ज्ञानयोग ते चिन्तनम् एतत्, भगवता एतत् सर्वं चिन्तनं। शंका अस्ति, एकविंशति श्लोके नरकस्य द्वारम् अत्र लिखन्ति, कारण व्याकरणमध्ये नृ
नृणये उन्नरकः द्रु संवरणे निच एक निमिष पश्यामि एकविंशति त्रयोदशे श्लोक अत्र क्रमाङ्कः हं? श्लोक क्रमाङ्कः 16.33 षोडशः एकविंशति एकविंशति एकविंशतितमः अस्तु एक आम् आम् नरकस्य द्वारम् त्रिविधं नरकस्य द्वारं कः प्रश्नः व्याकरणे अस्ति कृदन्तः नरकस्य नृनये योग उन नरकः द्वारं द्रु संवरणे निच न एकविंशतितमः न एकनिमिष कामक्रोध नरकस्य नृ वुन् वुन् प्रत्ययः नरकः नरक नृणाति नरक इति शब्दस्य अर्थः अस्ति तत्र नरकः शब्दः कथम् आगतः नृ नृ इति धातु धातु अस्ति ध्रु इति धातोः अर्थः किम् इति पश्यतु तत्र आम् आम् अष्टाध्यायी.com मध्ये ऊन् इति किती वुन् इति अपि एकः भिन्नः प्रत्ययः तेन नृणाति क्लेशं नयति इति नरकं नृणाति म्हणजे निर्माण करतो किंवा असं काहीतरी अर्थ असेल त्याचा न स्मरामि सम्यक् किन्तु तत्र पश्यतु नृ इति गणे द्वारं द्रु नरक म्हणजे क्लेश देणारा इति नरक या आणि अर्थाने द्वारंच त्याच्या खाली द्रु धातु अस्ति द्वारं द्वारं तस्य कृते अपि द्रु द्रु इति संवरणे इति अर्थः तस्य निजन्तं द्वारयति आणि द्वारयति म्हणजे भेद करतो असा त्या अर्थाने येतो द्वारयति भेद करतो या अर्थाने तो त्याचा अच प्रत्यय म्हणजे भेद करणं भेद इति अर्थाने ते द्वारं द्वार मोकळं करतं ना बंद करतं किंवा मोकळं करतं या असं काहीतरी अर्थ त्याच्यामध्ये येत असेल ध्रु दारयती म्हणजे ऍक्च्युली तो ध्रुव हा पुन्हा काय वेगळा आहे काय बघायला पाहिजे न स्मरामि सम्यक् किन्तु मम ऊहा अस्ति दारयति इति छेदनं करोति इति पश्यामः किन्तु द्रष्टव्यम् धन्यवाद धन्यवादः आचार्य पुरुषोत्तम महोदय किं प्रष्टुमिच्छति मम तु भिन्नचिन्तनमस्ति सम्यक् अस्ति वा अहं न जानामि तत्र शास्त्रप्रमाणं कार्यं वयं कुर्मः तत्र चिन्तनम् अस्ति एतत् तर्हि अस्माकं बहवः शास्त्रवचनं ये अस्ति तत् यदा सतिप्रथा अस्ति वा किञ्चित् अन्य अपि अस्ति वा तस्य बहु टीका जनाः तस्य निन्दा करोति न किमस्ति प्रत्यक्षं शास्त्रं किमस्ति तस्य विषये अधिकं चिन्तनं न स्यात् अनन्तरं किं वदामि तत्र एका कथाम् उक्तवान् किल रूढिविषये रूढी भिन्ना अस्ति शास्त्रमार्गः भिन्नः अस्ति तस्य विषये जनाः सर्वं न पश्यन्ति वाट्साप् यूनिवर्सिटी मध्ये कथम् आगच्छति सर्वं तथैव कुत्रचित् विपरीतम् आगच्छति तत् शास्त्रम् अस्ति इति अपि न यथा केवलं यथा शास्त्रे यदि सतिप्रथाः सन्ति चेत् कथं दशरथः अनन्तरं तस्य त्रीणि भार्याः तत्र जीविताः सन्ति किल ते सती न गच्छन्ति तथैव अहं वदामि प्रमाणं किम् अस्ति तत्र सर्वे जनाः किमर्थं सती इति प्रथा अनन्तरं कदा कुत्र कदा तस्य रूढी अभवत् तत् परम्परा नास्ति तस्यैव चातुर्वर्ण जन्मतः वर्ण
तस्यापि नास्ति रूढि अभवत् रूढिः अभवत् तद् हा केनचित् तत् कुत्रचित् तत् विपरीतं चिन्तनं कृत्वा स्थापितं वितरितुं तत्र तस्य स्थापितम् आणि ते जनाः गीतामध्ये यत् लिखितमस्ति चातुर्वर्ण्यं मया सृष्टम् एतदेव उद्धृतं हा उद्धरति परन्तु तत् ते अग्रे न वदति हा गुणकर्मविभागशः ते विस्मरन्ति आता तुम्ही हे जर बघितलं तिथे मीडिया मीडिया काय करतं जे काही आधीचा हा संदर्भ सांगत नाही ते काय बोलले फक्त अरे ते मीडिया तर साहेब मला तर असं वाटून राहिलं आता आपण हा अँड्रॉइड फोन फेकून द्यावा आणि परत जुना तो छोटा 3 इंच आपला 3 बोटाचा जो होता ना नोकिया काळा तोच मोबाईल घ्यावा की काय कारण याच्यामध्ये इतका हे होऊन राहिलं ना अरे बापरे बापरे आणि कोणत्याही गोष्टीवरून ते तत्वज्ञान सांगत राहतात कोणत्याही गोष्टीवरून व्हॉट्सअप युनिव्हर्सिटीला तेवढंच महत्व द्यायचं आपण बघावं पण तेवढंच महत्व द्यायचं ते स्वीकृत किती करायचं ते काय महत्व बघायला काही हरकत नाही पण कोणी काय बोलतो म्हणजे ते लगेच स्वीकृत करायला असं नाही सायंटिस्ट कसा असतो कोणी काय हा बोललं तर तो पहिल्यांदा त्याला झिडकारूनही टाकत नाही हा अयोग्य असंही म्हणत नाही आणि योग्य म्हणून स्वीकारत पण नाही नाही पण बघूया अशी आता माझी तरी अशी मानसिकता होऊन राहिली आहे की झिडकारण्याचीच होऊन राहिली आहे मी तर नाही असं पण झिडकायची पण गरज नाही ना म्हणजे असेल बुवा नसेलही मला तर फार असे विचित्र आता सायन्स तुम्ही जे सांगितलं ना AMIच्या मीटिंगच्या बद्दल तर मला माझे निष्णात डॉक्टर आहेत त्या म्हणजे फॅमिली डॉक्टर्स तर ते सुद्धा सांगतात म्हणे कित्येक जण त्या IMAच्या मीटिंगला फक्त नंतर दारू फुकट प्यायला मिळते चांगल्या प्रतीची याच्यासाठी आलेले असतात म्हणे त्यांचं त्या कॉन्फरन्समध्ये काहीही लक्ष नसतं म्हणे मस्तपैकी हे ट्रिपला करतात जातात म्हणे फिरतात मस्तपैकी बाहेर हा मस्त म्हणे हे करतात आणि ते त्यांचा काहीच त्याच्यात हे नसतं म्हणे कॉन्फरन्स मध्ये सहभाग तर जाऊच द्या म्हणे पण काही हे नसतं म्हणे ते आणि दुसऱ्यांना सुद्धा तसं प्रवृत्त करतात अरे काय पडलं याच्यात चल असं करून ते हे करतात आमच्या डॉक्टरांनी मला फारच आश्चर्य वाटलं नाही सगळे असे असतात असं नाही पण असे नाही काही सगळे असतातच नाही म्हणजे अपवाद सगळीकडे आहेत आता सत्व रज तम गुणही जना संती एव आता तुम्ही जसं सांगितलं तसंच त्याच विचाराचे ते डॉक्टर आहेत आमचे अगदी तुम्ही जे म्हटलं ना की तुम्ही जेव्हा प्रेसिडेंट होता तेव्हा तुम्ही मध्ये अलाव केलं नाही तसंच त्यांचं पण आहे म्हणजे ते अजूनही किंवा आता आहे यांनी सांगितलं ना मॅडमनी पण तिकडे भगिनी म्हणाले ना हा की तेव्हा दक्षिणेमध्ये साऊथ हा मध्ये कॉन्फरन्सला नाही अलाउड नाही अलाउड हा परंतु तुम्हाला सांगतो माझा अनुभव आता जेव्हा या चांगल्या आता ह्या प्रथित यश ट्रॅव्हल्स आहेत आपल्या केसरी सारखे सुद्धा त्या एका त्यांच्या तिकडच्या कुठल्याही टूर असो एक रात्र अशी असते म्हणजे एक नाईटचं जेवण अशा ठिकाणी ठेवतात ते की तिथं सगळं फ्री मध्ये म्हणजे बिअर दारू सगळं फ्री मध्ये आणि त्याच्यासाठी लोक जीव टाकतात अक्षरशः म्हणजे मी पाहिलं की त्या ठिकाणी गेले की सर्वात पहिले स्वतःची जागा शिकून घेणे आणि काउंटरवर जाऊन आपला नंबर लावणे याच्यातच सगळा आटापिटा त्यांचा इतका म्हणजे विचित्र वाटते ना ते की ते जसं काही काम स्वतःसाठीच त्यालाच आलेले काम असतात म्हणतात काम आणि आसक्ती हा आसक्ती ते काम माझ्या आणि मनात आसक्ती आता हा हे आणि आता नरकाचं मी द्वार आहे आता 2-4 दिवसापासून मी हेच सहज आलं माझ्या डोक्यामध्ये सक्ती आसक्ती निवृत्ती आणि त्याला एक आणखीन काय म्हणतात